सर्वं जगदम्बार्पणमस्तु। जगदम्बायै नमः। श्री अथ एकविंशोऽध्यायः। श्रीनारायण उवाच। श्रीकृष्णं मनसा ध्यात्वा रक्षः कृष्णपरायणः ब्राह्मे मुहूर्ते च उत्थाय पुष्पतल्पात् मनोहरात् रात्रिवासः परित्यज्य स्नात्वा मङ्गलवारिणा दौते च वाससे धृत्वा कृत्वा तिलकम् उज्ज्वलं चकार आह्निकम् आवश्यम् अभीष्टदेववन्दनं दधि आज्य मधुलाजांश्च ददर्श वस्तु मङ्गलम् रत्नश्रेष्ठं मणिश्रेष्ठं वस्त्रश्रेष्ठं च काञ्चनं ब्राह्मणेभ्यो ददौ भक्त्या यथा नित्यं च नारद अमूल्यरत्नं यत्किञ्चित् मुक्ता माणिक्यहीरकं ददौ विप्राय गुरवे यात्रा मङ्गलहेतवे गजरत्नम् अश्वरत्नं धनरत्नं मनोहरं ददौ सर्वं दरिद्राय विप्राय मङ्गलाय च भाण्डाराणां सहस्राणि नगराणां 2,00,000 ग्रामाणां शतकोटिं च ब्राह्मणाय ददौ मुदा पुत्रं कृत्वा तु राजेन्द्रं सर्वेषु दानवेषु च पुत्रं समर्प्य भार्यां तां राज्यं च सर्वसम्पदं प्रजा अनुचरसङ्गं च भाण्डारं वाहनादिकं स्वयं सन्नाहयुक्तश्च धनुष्पाणिः बभूवः भृत्यधारा क्रमेण एव चकार सैन्यसञ्चयम् अश्वानां च 3,00,000 वरहस्तिनां रथानाम् अयुधेन एव धानुष्कानां त्रिकोटिभिः वर्मिणां च शूलिनां च त्रिकोटिभिः कृता सेना परिमिता दानवेन्द्रेण नारद तस्यां सेनापतिश्चैव युद्धशास्त्रविशारदः महारथः स विज्ञेयः रथिनां प्रवरो रणे 3,00,000 अक्षौहिणी सेनापतिं कृत्वा नराधिपः 30 अक्षौहिणी बाण्डौघं च चकारः बहिर्बभूव शिविरात् मनसा श्रीहरिं स्मरन् रत्नेन्द्रसारनिर्माण विमानमारुरोहसः गुरुवर्गान् पुरस्कृत्य प्रययौ शङ्कर अन्तिकं पुष्पभद्रा नदीतीरे यत्र अक्षयवटः शुभः सिद्धाश्रमं च सिद्धानां सिद्धिक्षेत्रं च नारद कपिलस्य तपस्थानं पुण्यक्षेत्रे च भारते पश्चिम उदधि पूर्वं च मलयस्य च पश्चिमे श्रीशैल उत्तरभागे च गन्धमादन दक्षिणे 5 योजन विस्तीर्णा दैर्घ्यं शतगुणा तथा शुद्धस्फटिकशङ्काशा भारते च सुपुण्यदा शाश्वती जलपूर्णा च पुष्पभद्रा नदी शुभा लवण अब्धिप्रिया भार्या शाश्वतसौभाग्य संयुता शरावती मिश्रिता च निर्गता सा हिमालयात् गोमतीं वामतः कृत्वा प्रविष्टा पश्चिम उदधौ तत्र गत्वा शङ्खचूडः ददर्श चन्द्रशेखरं वटमूले सम् आसीनं सूर्यकोटिसमप्रभं कृत्वा योगासनं दृष्ट्वा मुद्रायुक्तं च सस्मितं शुद्धस्फटिकसङ्काशं ज्वलन्तं ब्रह्मतेजसा त्रिशूलपट्टिशधरं व्याघ्रचर्म अम्बरम्बरं भक्तमृत्युहरं शान्तं गौरीकान्तं मनोहरं तपसां फलदातारं सर्वसम्पदाम् आशुतोषं प्रसन्न हास्यं भक्तानुग्रहकातरं विश्वनाथं विश्वबीजं विश्वरूपं च विश्वजं विश्वम्भरं विश्ववरं विश्वसंहारकारकं कारणं कारणानां च नरक अर्णवतारणं ज्ञानप्रदं ज्ञानबीजं ज्ञानानन्दं सनातनम् अवरुह्य विमानात् च तं दृष्ट्वा दानवेश्वरः सर्वैः सार्धं भक्तियुक्तः शिरसा प्रणनाम सः वामतः भद्रकाळीं च स्कन्दं च तत्पुरस्थितम् आशिषं च ददौ तस्मै काळीस्कन्दश्च शङ्करः उत्तस्तुः आगतं दृष्ट्वा सर्वे नन्दीश्वरादयः परस्परं च भाषन्ते चक्रुः तत्र च साम्प्रतं राजा कृत्वा च सम्भाषाम् उवास शिवसन्निधौ प्रसन्न आत्मा महादेवः भगवान् तम् उवाचः महादेव उवाच विधाता जगतां ब्रह्मा पिता धर्मस्य धर्मवित् मरीचिः तस्य पुत्रश्च वैष्णवाः चापि धार्मिकः कश्यपश्चापि तत्पुत्रः धर्मिष्ठश्च प्रजापतिः दक्षः प्रीत्या ददौ तस्मै भक्त्या कन्याः त्रयोदश
तासु एका च धनुः साध्वी तत्सौभाग्यविवर्धिता। चत्वारिंशद्धनोः पुत्राः दानवाः तेजसा उल्बणाः। तेषु एकः विप्रचित्तिश्च महाबलपराक्रमः। तत्पुत्रः धार्मिकः दम्भः विष्णुभक्तः जितेन्द्रियः। जजाप परमं मन्त्रं पुष्करे लक्षवत्सरं। शुक्राचार्यं गुरुं कृत्वा कृष्णस्य परमात्मनः। तदा त्वां तनयं प्राप परं कृष्णपरायणं। पुरा त्वं पार्षदः गोपः गोपेषु अपि सुधार्मिकः। अधुना राधिका शापात् भारते दानवेश्वरः। आब्रह्मस्तम्भपर्यन्तं तुच्छं मेने च वैष्णवः। सालोक्य सार्ष्टिसायुज्य सामीप्यं च हरेः अपि दीयमानं न गृह्णन्ति वैष्णवाः सेवनं विना। ब्रह्मतत्त्वम् अमरत्वं वा तुच्छं मेने च वैष्णवः। इन्द्रत्वं वा मनुत्वं वा न मेने गणनासु च। कृष्णभक्तस्य ते किं वा देवानां विषये भ्रमे। देहि राज्यं च देवानां मत्प्रीतिं रक्ष भूमिप। सुखं स्वराज्ये त्वं तिष्ठ देवाः तिष्ठन्तु वैपदे। अलम्भूतविरोधेन सर्वे कश्यपवंशजाः। यानि कानि च पापानि ब्रह्महत्यादिकानि च। ज्ञातिद्रोहस्य पापानि कलां न अर्हन्ति षोडशीं। स्वसम्पदां च हानिं च यदि राजेन्द्र मन्यसे। सर्व अवस्था च समतां केषां याति च सर्वदा। ब्रह्मणश्च तिरोभावः लये प्राकृतिके सदा। आविर्भावः पुनः तस्य प्रभावात् ईश्वर इच्छया। ज्ञानवृद्धिश्च तपसा स्मृतिलोपश्च निश्चितं। करोति सृष्टिं ज्ञानेन स्रष्टासोऽपि क्रमेण च। परिपूर्णतमः धर्मः सत्ये सत्याश्रये सदा। त्रिभागः सः अपि त्रेतायां द्विभागः द्वापरे स्मृतः। एकभागः कलौ पूर्वं तद् अंशश्च क्रमेण च। कलामात्रं कलेः शेषे कुह्वां चन्द्रकला यथा। यादृक्तेजः रवेः ग्रीष्मे न तादृक् शिशिरे पुनः। दिनेषु यादृक् मध्याह्ने सायं प्रातः न तत्समम्। उदयं याति कालेन बालतां च क्रमेण च। प्रकाण्डतां च तत्पश्चात् काले अस्तं पुनरेति सः। दिने यत् क्षण्णतां याति कालेन दुर्दिने गणे। राहुग्रस्ते कम्पितश्च पुनरेव प्रसन्नतां। परिपूर्णतमश्चन्द्रः पूर्णिमायां च जायते। तादृशो न भवेत् नित्यं क्षयं याति दिने दिने। पुनश्च पुष्टिमायाति परं कुह्वा दिने दिने। सम्पद्युक्तः शुक्लपक्षे कृष्णे म्लानश्च लक्ष्मणा। राहुग्रस्ते दिने म्लानः दुर्दिने न विरोचते। काले चन्द्रः भवेत् शुक्लः भ्रष्टश्रीः कालभेदतः। भविष्यति बलिः च इन्द्रः भ्रष्टश्रीः सुतले अधुना। कालेन पृथ्वी सस्याढ्या सर्व आधारा वसुन्धरा। काले जले निमग्ना सा तिरोभूता अम्बुविप्लुता। काले नश्यन्ति विश्वानि प्रभवन्ति एव कालतः। चराचराश्च कालेन नश्यन्ति प्रभवन्ति च। ईश्वरस्य एव समता ब्रह्मणः परमात्मनः। अहं मृत्युञ्जयः यस्मात् असंख्यं प्राकृतं लयम्। आदर्शं च अपि द्रक्ष्यामि वारं वारं पुनः पुनः। स च प्रकृतिरूपश्च स एव पुरुषः स्मृतः। स च आत्मा स च जीवश्च नानारूपधरः परः। करोति सततं यः हि तन्नाम गुणकीर्तनं। काले मृत्युं सः जयति जन्मरोगभयं जरां। सृष्टा कृतः विधिः तेन पाता विष्णुः कृतः भवेत्। अहं कृतश्च संहर्ता वयं विषयिणः कृताः। कालाग्निरुद्रं संहारे नियोज्य विषये नृप। अहं करोमि सततं तन्नाम गुणकीर्तनं। तेन मृत्युञ्जयः अहं च ज्ञानेन अनेन निर्भयः। मृत्युः मृत्युभयात् याति वैनतेयात् इव उरगाः। इत्युक्त्वा स च सर्वेशः सर्वभावेन तत्परः। विरराम च शम्भुश्च सभामध्ये च नारद। राजा तद्वचनं श्रुत्वा
प्रशंस पुनः पुनः उवाच मधुरं देवं परं विनयपूर्वकं शङ्खचूड उवाच त्वया यत्कथितं देव न अन्यथा वचनं स्मृतं तथापि किञ्चित् यथार्थं श्रूयतां मन्निवेदनं ज्ञातिद्रोहे महत्पापं त्वया उक्तम् अधुना च यत् गृहीत्वा तस्य सर्वस्वं कुतः प्रस्थापितः बलिः मया समृद्धं सर्वम् ऊर्ध्वम् ऐश्वर्यम् ईश्वर सुतलाच्च समुद्धर्तुं न अलं तत्र गदाधरः स भ्रातृकः हिरण्याक्षः कथं देवैश्च हिंसितः शुम्बादयश्च असुराः च कथं देवैः निपातिताः पुरा समुद्रमथने पीयूषं भक्षितं सुरैः क्लेशभाजः वयं तत्र ते सर्वे फलभोगिनः क्रीडाभाण्डमिदं विश्वं प्रकृतेः परमात्मनः यस्मै यत्र स ददाति तस्य ऐश्वर्यं भवेत् तथा देवदानवयोः वादः शाश्वतनैमित्तिकः सदा पराजयः जयः तेषां काले अस्माकं क्रमेण च तदा आवयोः विरोधे वा आगमनं निष्फलं परं समसम्बन्धिनः बन्धोः ईश्वरस्य महात्मनः इयं ते महती लज्जा युद्धे अस्माभिः सह अधुना जये ततो अधिका कीर्तिः हानिश्चैव पराजये इत्येतत् वचनं श्रुत्वा प्रहस्य च त्रिलोचनः यथा उचितम् उत्तरं तम् उवाच दानवेश्वरं महादेव उवाच युष्माभिः सह युद्धे मे ब्रह्मवंशसमुद्भवैः का महती राजन् अकीर्तिः वा पराजये युद्धम् आदौ हरेः एव मधुना कैटभेन च हिरण्यकशिपोः चैव सह तेन आत्मना नृप हिरण्याक्षस्य युद्धं च पुनः तेन गदाभृता त्रिपुरैः सह युद्धं च मयापि च पुरा कृतं सर्वेश्वर्याः सर्वमातुः प्रकृत्याश्च बभूवः सह शुम्बादिभिः पूर्वं समरः परम अद्भुतः पार्षदप्रवरः त्वं च कृष्णस्य परमात्मनः ये हताश्च दैत्येयाः न हि के अपि त्वया समाः कालज्जा महती राजन् मम युद्धे त्वया सह सुराणां शरणस्य एव प्रेषितश्च हरेः अंहः हरेः अहो देहि राज्यं च देवानाम् इति मे निश्चितं वचः युद्धं वा कुरु मत्सार्धं वाग्व्यये किं प्रयोजनम् इत्युक्त्वा शङ्करः तत्र विरराम च नारद उत्तस्थौ शङ्खचूडश्च हि अमात्यैः सह सत्वरम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रसंहितायां नवमस्कन्धे नारायण नारद संवादे शङ्खचूडकृते प्रबोधवाक्यवर्णनं नाम एकविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वाविंशोऽध्यायः। श्रीनारायण उवाच शिवं प्रणम्य शिरसा दानवेन्द्रः प्रतापवान् सम् आरुरोह यानं च सह अमात्यैः स सत्वरः शिवः स्वसैन्यं देवांश्च प्रेरयामास सत्वरं दानवेन्द्रः स सैन्यश्च युद्ध आरम्भे बभूवः स्वयं महेन्द्रः युयुधे सार्धं च वृषपर्वणा भास्करः युयुधे विप्रचित्तिना सह सत्वरः दम्भेन सह चन्द्रश्च चकार परमं रणं कालस्वरेण कालश्च गोकर्णेन हुताशनः कुबेरः कालकेयेन विश्वकर्मामयेन च भयङ्करेण मृत्युश्च संहारेण यमः तथा विकङ्कणेन वरुणः चञ्चलेन समीरणः बुधश्च घृतपृष्ठेन रक्ताक्षेण शनैश्चरः जयन्तः रत्नसारेण बसवः वर्चसां गणैः अश्विनौ च दीप्तिमता धूम्रेण नलकूबरः दुरन्दरेण धर्मश्च उषाक्षेण च मङ्गलः शोभाकरेण वैभानुः पिठरेण च मन्मथः गोदामुखेन चूर्णेन
खड्गेन च ध्वजेन च काञ्चीमुखेन पिण्डेन धूम्रेण सहनन्दिना विश्वेन च पलाशेन आदित्याद्या युयुधुः परे एकादश च रुद्रा वै एकादश भयङ्करैः महामारी च युयुधे च उग्रचण्डादिभिः सह नन्दीश्वरादयः सर्वे दानवानां गणैः सह युयुधुश्च महायुद्धे प्रलये अपि भयङ्करे वटमूले च शम्भुश्च तस्थौ काल्या सुधेन च सर्वे च युयुधुः सैन्यसमूहाः सततं मुने रत्नसिंहासने रम्ये कोटिभिः दानवैः सह उवास शङ्खचूडश्च रत्नभूषणभूषितः शङ्करस्य च ये योधा दानवैश्च पराजिताः देवाश्च दुद्रुवुः सर्वे भीताश्च क्षतविग्रहाः चकारकोपं स्कन्दश्च देवेभ्यश्च अभयं ददौ बलं च स्वर्गणानां च वर्धयामास तेजसा सह अयम् एकश्च युयुधे दानवानां गणैः सह अक्षौहिणीनां शतकं समरे च जगान सह असुरान् पातयामास काली कमललोचना पपौ रक्तं दानवानाम् अतिक्रुद्धा ततः परं दक्षलक्षगजेन्द्राणां शतलक्षं च कोटिशः समादाय एकहस्तेन मुखे चिक्षेपलीलया कबन्धानां सहस्रं च ननर्त समरे मुने स्कन्दस्य शरजालेन दानवाः क्षतविग्रहाः भीताश्च दुद्रुवुः सर्वे महारणपराक्रमाः वृषपर्वा विप्रचित्तिः दम्भश्चापि विकङ्कणः स्कन्देन सार्धं युयुधुः ते सर्वे विक्रमेण च महामारी च युयुधे न बभूव पराङ्मुखे बभूवुः ते च संक्षुब्धाः स्कन्दस्य शक्तिपीडिताः न दुद्रुवुः भयात् स्वर्गे पुष्पवृष्टिः बभूवः स्कन्दस्य समरं दृष्ट्वा महारौद्रं समुल्बणं दानवानां क्षयकरं यथा प्राकृतिकः लयः राजा विमानमारुह्य चकार बाणवर्षणं नृपस्य शरवृष्टिश्च घनस्य वर्षणं यथा महाघोर अन्धकारश्च वह्नि उत्थानं बभूव च देवाः प्रदुद्रुवुः सर्वे अपि अन्ये नन्दीश्वरादयः एक एव कार्तिकेयः तस्थौ समरमूर्धनि पर्वतानां च सर्पाणां शिलानां शाकिनां तथा नृपश्चकार वृष्टिं च दुर्वारं च भयङ्करीं नृपस्य शरवृष्ट्या च प्रहितः शिवनन्दनः नीहारेण च सान्द्रेण प्रहितः भास्करः यथा धनुश्चिच्छेदस्कन्दस्य दुर्वहं च भयङ्करः बभञ्ज च रथं दिव्यं चिच्छेद रथपीठकान् मयूरं जर्जरीभूतं दिव्य अस्त्रेण चकारसः शक्तिं चिक्षेप सूर्य आभं तस्य वक्षस्य घातिनीं क्षणं मूर्छां च सम्प्राप बभूव चेतनः पुनः गृहीत्वा तद्धनुः दिव्यं यद्दत्तं विष्णुना पुरा रत्नेन्द्रसारनिर्माण यानमारुह्य कार्तिकः शस्त्र अस्त्रं च गृहीत्वा च चकार रणमुल्बणं सर्पांश्च पर्वतांश्चैव वृक्षांश्च प्रस्तरान् तथा सर्वांश्चिच्छेदकोपेन दिव्यास्त्रेण शिवात्मजः वह्निं निर्वापयामास पार्जन्येन प्रतापवान् रथं धनुश्च चिच्छेद शङ्खचूडस्य लीलया सन्नाहं सारथिं चैव किरीटं मुकुटोज्ज्वलं चिक्षेपशक्तिं शुक्लाभां दानवेन्द्रस्य वक्षसि मूर्छां सम्प्राप राजा च चेतनश्च बभूवः आरुरोह यानम् अन्यत् धनुः जग्राह सत्वरः चकार शरज्जालं च मायया मायिनाम्बरः गुहं चच्छाद समरे शरजालेन नारद जग्राह शक्तिमव्यग्रां शतसूर्यसमप्रभां प्रलयाग्निशिखारूपां विष्णोः च तेजसावृतां चिक्षेपतां च कोपेन महावेगेन कार्तिके पपातशक्तिः तद्गात्रे वह्निराशिः इव उज्ज्वला मूर्छां सम्प्राप शक्त्या च कार्तिकेयः महाबलः कालीं गृहीत्वा तं क्रोडे
काली गृहीत्वा तं क्रोडे निनाय शिवसन्निधौ शिवस्तं चापि ज्ञानेन जीवयामास लीलया ददौ बलम् अनन्तं च सम् उत्तस्थौ प्रतापवान् काली जगाम समरं रक्षितुं कार्तिकस्य या वीराः ताम् अनुजग्मुश्च ते च नन्दीश्वरादयः सर्वे देवाश्च गन्धर्वाः यक्षराक्षसकिन्नराः वाद्यभाण्डाश्च बहुशः शतशः मधुवाहकाः सा च गत्वा अथ सङ्ग्रामं सिंहनादं चकार च देव्याश्च सिंहनादेन प्रापुः मूर्छां च दानवाः अट्टाटहासम् अशिवं चकार च पुनः पुनः दृष्ट्वा पपौ च माध्वीकं ननर्त रणमूर्धनि उग्रदंष्ट्रा च उग्रदण्डा कोटवती च पपौ मधु योगिनी डाकिनीनां च गणाः सुरगणादयः दृष्ट्वा कालीं शङ्खचूडः शीघ्रम् आजौ समाययौ दानवाश्च भयं प्रापु राजा तेभ्यो अभयं ददौ काली चिक्षेपवह्निं च प्रलयाग्निशिखोपमं राजा निर्वापयामास पार्जन्येन च लीलया चिक्षेपवारुणं सा च तीव्रं स च महदद्भुतं गान्धर्वेण च चिच्छेद दानवेन्द्रश्च लीलया माहेश्वरं प्रचिक्षेप काली वह्निशिखोपमं राजा जगान तं शीघ्रं वैष्णवेन च लीलया नारायणास्त्रं सा देवी चिक्षेप मन्त्रपूर्वकं राजा ननाम तद्दृष्ट्वा च अवरुह्य रथात् असौ ऊर्ध्वं जगाम तच्च अस्त्रं प्रलयाग्निशिखोपमं पपातशङ्खचूडश्च भक्त्या तं दण्डवत् भुवि ब्रह्मास्त्रं सा च चिक्षेप यत्नतः मन्त्रपूर्वकं ब्रह्मास्त्रेण महाराजः निर्वापं च चकारसः तदा चिक्षेप दिव्यास्त्रं सा देवी मन्त्रपूर्वकं राजा दिव्यास्त्रजालेन तन्निर्वाणं चकारः तदा चिक्षेपशक्तिं च यत्नतः योजन आयतां राजा दिव्यास्त्रजालेन शतखण्डां चकारः जग्राहमन्त्रपूतं च देवी पाशुपतं वृषा निक्षेपणं निरोद्धुं च वाग्बभूव अशरीरिणी मृत्युः पाशुपते नास्ति नृपस्य च महात्मनः यावदस्ति च मन्त्रस्य कवचं च हरेः इति यावत् सतीत्वम् अस्ति एव सत्याश्च नृपयोषितः तावद् अस्य जरा मृत्युः नास्ति इति ब्रह्मणः वचः इति आकर्ण्य भद्रकाली न तच्चिक्षेपशस्त्रकं शतलक्षं दानवानां जग्रास लीलयाच्छुदा ग्रस्तुं जगाम वेगेन शङ्खचूडं भयङ्करी दिव्यास्त्रेण सुतीक्षेण तीक्ष्णेन वारयामास दानवः खड्गं चिक्षेप सा देवी ग्रीष्मसूर्योपमं यथा दिव्यास्त्रेण दानवेन्द्रः शतखण्डं चकारसः पुनर्ग्रस्तुं महादेवी वेगेन च जगामतं सर्वसिद्धेश्वरः श्रीमान् बभृदे दानवेश्वरः वेगेन मुष्टिना काली कोपयुक्ता भयङ्करी बभञ्ज च रथं तस्य जगान सारथिं सती सा च शूलं प्रचिक्षेप प्रलयाग्निशिखोपमं वामहस्तेन जग्राह शङ्खचूडः स्वलीलया मुष्ट्या जगान तं देवी महाकोपेन वेगतः बभ्राम च तया दैत्यः क्षणं मूर्छाम् अवाप च क्षणेन चेतनां प्राप्य सम् उत्तस्थौ प्रतापवान् न चकार बाहुयुद्धं देव्या सह ननामतां देव्याश्च अस्त्रं सह चिच्छेद जग्राह च स्वतेजसा न अस्त्रं चिक्षेपतां भक्तः मातृभक्त्या तु वैष्णवः गृहीत्वा दानवं देवी भ्रामयित्वा पुनः पुनः ऊर्ध्वं च प्रापयामास महावेगेन कोपिता ऊर्ध्वात् पपात वेगेन शङ्खचूडः प्रतापवान् विपत्य च समुत्तस्थौ प्रणम्य भद्रकालिका रत्नेन्द्रसार निर्माणं विमानं सुमनोहरम् आरुरोह हर्षयुक्तः न विश्रान्तः महारणे दानवानां च क्षतजं सा देवी च पपौक्षुधा पीत्वा भुक्त्वा भद्रकाली जगाम शङ्कर अन्तिकम् उवाचरणवृत्तान्तं पौर्वापर्यं यथाक्रमं श्रुत्वा जहास शम्भुश्च दानवानां विनाशनं लक्ष्यं च दानवेन्द्राणां
अवशिष्टं रणे अधुना भुञ्जन्त्याः निर्गतं वक्त्रात् तद् अन्यं भुक्तम् ईश्वर सङ्ग्रामे दानवेन्द्रं च हन्तुं पाशुपतेन वै अवध्यः तव राजा इति वाग्बभूव अशरीरिणी राजेन्द्रश्च महाज्ञानी महाबलपराक्रमः न च चिक्षेप मयि अस्त्रं चिच्छेद मम सायकम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायणनारदसंवादे कालीशङ्खचूडयुद्धवर्णनं नाम 12विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ 13विंशोऽध्यायः। श्रीनारायण उवाच शिवः तत्त्वं समाकर्ण्य तत्त्वज्ञानविशारदः ययौ स्वयं च समरे स्वगणैः सह नारद शङ्खचूडः शिवं दृष्ट्वा विमानात् अवरुह्य च ननाम परया भक्त्या शिरसा दण्डवद्भुवि तं प्रणम्य च वेगेन विमानमारुरोह सः तूर्णं चकार सन्नाहं धनुर्जग्राह दुर्वहं शिवदानवयोः युद्धं पूर्णम् अब्धशतं पुरा न बभूवतुः अन्योन्यं ब्रह्मन् जय पराजयौ न्यस्तशस्त्रश्च भगवान् न्यस्तशस्त्रश्च जानवः रथस्थः शङ्खचूडश्च वृषस्थः वृषभध्वजः दानवानां च शतकम् उद्धृतं च बभूवः रणे ये मृताः शम्भुः जीवयामास तान् विभुः एकस्मिन्नन्तरे वृद्धब्राह्मणः परम आतुरः आगत्य च रणस्थानम् उवाच दानवेश्वरं वृद्धब्राह्मण उवाच देहि भिक्षां च राजेन्द्र मह्यं विप्राय साम्प्रतं त्वं सर्वसम्पदां दाता यन्मे मनसि वाञ्छितं निरीहाय च वृद्धाय त्रिषिताय च साम्प्रतं पश्चात् त्वां कथयिष्यामि पुरः सत्यं च कुर्वती ओमित्युवाच राजेन्द्रः प्रसन्नवदन ईक्षणः कवचार्तिं जनश्च अहम् इति उवाच अतिमायया तच्छ्रुत्वा कवचं दिव्यं जग्राह हरिरेव च शङ्खचूडस्य रूपेण जगाम तुलसीं प्रति गत्वा तस्या मायया च वीर्य आधानं चकारः अथ शम्भुः हरेः शूलं जग्राह दानवं प्रति ग्रीष्म मध्याह्न मार्ताण्ड प्रलयाग्निशिकोपमं दुर्निवार्यं च दुर्दर्शम् अव्यर्थं वैरिघातकं तेजसा चक्रतुल्यं च सर्वशास्त्र अस्त्रसारकं शिवकेशवयोः अन्यैः दुर्वहं च भयङ्करं धनुस्सहस्रं दैर्घ्येण प्रस्थेन शतहस्तकं सजीवं ब्रह्मरूपं च नित्यरूपम् अनिर्दिशं संहर्तुं सर्वब्रह्माण्डम् अलं यत् स्वीयलीलया चिक्षेपतोलनं कृत्वा शङ्खचूडे च नारद राजा चापं परित्यज्य श्रीकृष्णचरणाम्बुजं ध्यानं चकार भक्त्या च कृत्वा योगासनं धिया शूलं च भ्रमणं कृत्वा पपात दानव उपरि चकार भस्मसात्तं च सरथं च अथ लीलया राजा धृत्वा दिव्यरूपं किशोरं गोपवेशकं द्विभुजं मुरलीहस्तं रत्नभूषणभूषितं रत्नेन्द्रसारनिर्माणं वेष्टितं गोपकोटिभिः गोलोकात् आगतं यानम् आरुरोह पुरं ययौ गत्वा ननाम शिरसा स राधाकृष्णयोः मुने भक्त्या च चरणाम्बोजं रासे वृन्दावने वने सुधामानं च तौ दृष्ट्वा प्रसन्नवदन ईक्षणौ क्रोडे चक्रतुः अत्यन्तं प्रेम्णा अतिपरिसंयुतौ अथ शूलं च वेगेन प्रययौ तं च सादरम् अस्तिभिः शङ्खचूडस्य शङ्खजातिः बभूवः नानाप्रकाररूपेण शश्वत्पूतासुर अर्चने प्रशस्तं शङ्खतोयं च देवानां प्रीतिदं परं तीर्थतोयस्वरूपं च पवित्रं शम्भुना विना शङ्खशब्दः भवेत् यत्र तत्र लक्ष्मीः सुसंस्थिरा स स्नातः सर्वतीर्थेषु यः स्नातः शङ्खवारिणा
शङ्कः हरेः अधिष्ठानं यत्र शङ्कः ततो हरिः तत्रैव वसते लक्ष्मीः दूरीभूतम् अमङ्गलं स्त्रीणां च शङ्खध्वनिभिः शूद्राणां च विशेषतः भीता रुष्टा याति लक्ष्मीः तत्स्थलात् अन्यदेशतः शिवः अपि दानवं हत्वा शिवलोकं जगामः प्रकृष्टः वृषभारूढः स्वगणैश्च समावृतः सुराः स्वविषयं प्रापुः परमानन्दसंयुताः नेदुः दुन्दभयः स्वर्गे जगुः गन्धर्वकिन्नराः बभूव पुष्पवृष्टिश्च शिवस्य उपरि सन्ततं प्रशंसुः सुराः तं च मुनीन्द्रप्रवरादयः इति श्रीमद्भागवते देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां नवमस्कन्धे शङ्खचूडवध वर्णनं नाम त्रयोविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्विंशोऽध्यायः। नारद उवाच नारायणश्च भगवान् वीर्यादानं चकारः तुलस्यां केन रूपेण तन्मे व्याख्यातुम् अर्हसि। श्रीनारायण उवाच नारायणश्च भगवान् देवानां साधनेषु च शङ्खचूडस्य कवचं गृहीत्वा विष्णुमायया पुनर्विधाय तद्रूपं जगाम तत्स्थतिगृहं पातिव्रतस्य नाशेन शङ्खचूडजिगांसया दुन्दुबिम्बादयामास तुलसीद्वारसन्निधौ जयशब्दं च तद्वारे बोधयामास सुन्दरीम् तच्छ्रुत्वा च रवं साध्वी परमानन्दसंयुता राजमार्गे गवाक्षेण ददर्श परम आदरात् ब्राह्मणेभ्यः धनं दत्त्वा कारयामास मङ्गलं बन्दिभ्यः भिक्षुकेभ्यश्च वाचिभ्यश्च धनं ददौ आवरुह्य रथाद्देवः देव्याश्च भवनं ययौ अमूल्यरत्ननिर्माणं सुन्दरं सुमनोहरं दृष्ट्वा च पुरतः कान्तं सातं कान्तं मुदान्विता तत्पादं क्षालयामास ननाम च रुरोध च रत्नसिंहासने रम्ये वासयामास कामुकी ताम्बूलं च ददौ तस्मै कर्पूरादि सुवासितम् अद्य मे सफलं जन्म जीवनं च बभूवः रणे गतं च प्राणेशं पश्यन्त्याश्च पुनर्ग्रहे सस्मिता स कटाक्षं च सखामा पुलकाङ्किता पप्रच्छ रणवृत्तान्तं कान्तं मधुरया गिरा तुलसी उवाच असंख्य विश्वसंहर्त्रा सार्धम् आजौ तव प्रभो कथं बभूव विजयः तन्मे ब्रूहि कृपानिधे तुलसी वचनं श्रुत्वा प्रहस्य कमलापतिः शङ्खचूडस्य रूपेण ताम् उवाच अमृतं वचः श्रीभगवानुवाच आवयोः समरः कान्ते पूर्णम् अब्धं बभूवः नाशः बभूव सर्वेषां दानवानां च कामिनी प्रीतिं च कारयामास ब्रह्मा च स्वयं आवयोः देवानाम् अधिकारश्च प्रदत्तः तस्य च आज्ञया मया गतं स्वभवनं शिवलोकं शिवः गतः इत्युक्त्वा जगतां नाथः शयनं च चकारः रेमे रमापतिः तत्र रामया सह नारद स साध्वी सुखसंभोगात् आकर्षण व्यतिक्रमात् सर्वं वितर्कयामास कस्त्वम् एव इति उवाच सा तुलसी उवाच को वा त्वं वद मायेश भुक्ता अहं मायया त्वया दूरीकृतं मत्सतीत्वं यद् अतः त्वां शपामि हे। तुलसी वचनं श्रुत्वा हरिः शापभयेन च ददार लीलया ब्रह्मन् सुमूर्तिं सुमनोहरं ददर्श पुरतः देवी देवदेवं सनातनं नवीननीरदश्यामं शरत्पङ्कजलोचनं कोटिकन्दर्पलीलाभं रत्नभूषणभूषितम् ईषद्हास्यं प्रसन्न हास्यं शोभितं पीतवाससं तं दृष्ट्वा कामिनी कामं मूर्छां सम्प्राप लीलया पुनश्च चेतनां प्राप्य पुनः सा तम् उवाचः तुलसी उवाच हे नाथ ते दया नास्ति पाषाणसदृशस्य च छलेन धर्मभङ्गेन मम स्वामी त्वया हतः पाषाणहृदयः त्वं हि दयाहीनः यतः प्रभो तस्मात् पाषाणरूपः त्वं भवेदेव भव अधुना ये वदन्ति
च साधुं त्वां ते भ्रान्ता हि न संशयः भक्तः विना अपराधेन परार्थे च कथं हतः भृशं रुरोध शोकार्ता विललाप मुहुर्मुहुः ततश्च करुणां दृष्ट्वा करुणारससागरः नयेन तां बोधयितुम् उवाच कमलापतिः श्रीभगवानुवाच तपस्त्वया कृतं भद्रे मदर्थे भारते चिरं त्वदर्थे शङ्खचूडश्च चकार सुचिरं तपः कृत्वा त्वां कामिनीं सह अपि विजहार च तत्क्षणात् अधुना दातुम् उचितं तव एव तपसः फलम् इदं शरीरं त्यक्त्वा च दिव्यदेहं विदाय च रामे रमा मया सार्धं त्वं रमा सदृशी भव इयं तनुः नदी रूपा गण्डकी इति च विश्रुता पूता सुपुण्यदा नृणां पुण्ये भवतु भारते तव केशसमूहश्च पुण्यवृक्षः भविष्यति तुलसी केशसम्भूता तुलसी इति च विश्रुता त्रिषु लोकेषु पुष्पाणां पत्राणां देवपूजने प्रधानरूपा तुलसी भविष्यति वर आनने स्वर्गे मर्त्ये च पाताले गोलोके मम सन्निधौ भव त्वं तुलसी वृक्षवरा पुष्पेषु सुन्दरी गोलोके विरजातीरे रासे वृन्दावने वने भाण्डीरे चम्पकवने रम्ये चन्दनकानने माध्वी केतकी कुन्द मालिका मालती वने वासः ते अत्र एव भवतु पुण्यस्थानेषु पुण्यदः तुलसीतरुमूलेषु पुण्यदेशेषु पुण्यदम् अधिष्ठानं च तीर्थानां सर्वेषां च भविष्यति तत्र एव सर्वदेवानां मम अधिष्ठानमेव च तुलसीपत्रपतनप्राप्तये च वरानने स स्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः तुलसीपत्रतोयेन यः अभिषेकं समाचरेत् सुधाघटसहस्राणां या तुष्टिः तु भवेत् हरेः सा च तुष्टिः भवेत् नूनं तुलसीपत्रदानतः गवाम् अयुधदानेन यत्फलं तत्फलं भवेत् तुलसीपत्रदानेन तत्फलं कार्तिके सति तुलसीपत्रतोयं च मृत्युकाले च यो लभेत् मुच्यते सर्वपापेभ्यः विष्णुलोके महीयते नित्यं यः तुलसीतोयं भुङ्क्ते भक्त्या च मानवः लक्ष अश्वमेधजं पुण्यं सम्प्राप्नोति च स मानवः तुलसीं स्वकरे कृत्वा धृत्वा देहे च मानवः प्राणान् त्यजति तीर्थेषु विष्णुलोकं च गच्छति तुलसीकाष्ठनिर्माण मालां गृह्णाति यो नरः पदे पदे अश्वमेधस्य लभते निश्चितं फलं तुलसीं स्वकरे कृत्वा स्वीकारं यः न रक्षति स याति कालसूत्रं च यावत् चन्द्रदिवाकरौ करोति मिथ्याशपथं तुलस्यां यो अत्र मानवः स याति कुम्भीपाकं च यावद् इन्द्राः चतुर्दश तुलसीतोयकणिकां मृत्युकाले च यो लभेत् रत्नयानं समारुह्य वैकुण्ठे प्राप्यते ध्रुवं पूर्णिमायाम् अमायां च द्वादश्यां रविसङ्क्रमे तैल अभ्यङ्गं च कृत्वा च मध्याह्ने निशि सन्ध्ययोः अशौचे अशुचिकाले ये रात्रिवासः अन्विताः नराः तुलसीं ये विचिन्वन्ति ते चिन्तन्ति हरेः शिरः त्रिरात्रं तुलसीपत्रं शुद्धं पर्युषितं सति श्राद्धे व्रते च दाने च प्रतिष्ठायां सुर अर्चने भूगतं तोयपतितं यद्दत्तं विष्णवे सति शुद्धं च तुलसीपत्रं क्षालनात् अन्यकर्मणि वृक्ष अधिष्ठातृदेवीया गोलोके च निरामये कृष्णेन सार्धं नित्यं च नित्यक्रीडां करिष्यसि नदी अधिष्ठातृदेवीया भारते च पुण्यदा लवणोदस्य सा पत्नी मद अंशस्य भविष्यति त्वं च स्वयं महासाध्वी वैकुण्ठे मम सन्निधौ रमा समा च रामा च भविष्यसि न संशयः अहं च शैलरूपेण गण्डकी तीरसन्निधौ अधिष्ठानं करिष्यामि भारते तव शापतः
संख्याः तत्र कीटाः तीक्ष्णदंष्ट्रावरायुधैः तच्छिलाकुहरे चक्रं करिष्यन्ति मदीयकम् एकद्वारं चतुश्चक्रं वनमालाविभूषितम् नवीन नीरद आकारं लक्ष्मीनारायण अभिधम् एकद्वारं चतुश्चक्रं नवीन नीरद उपमं लक्ष्मीजनार्दनः ज्ञेयः रहितः वनमालया द्वारद्वये चतुश्चक्रं गोष्पदेन विराजितम् रघुनाथ अभिधं ज्ञेयं रहितं वनमालया अधिक्षुद्रं द्विचक्रं च नवीन जलदप्रभं तद् वामन अभिधं ज्ञेयं रहितं वनमालया अतिक्षुद्रं द्विचक्रं च वनमाला विभूषितं विज्ञेयं श्रीधरं रूपं श्रीप्रदं गृहिणां सदा स्थूलं च वर्तुल आकारं रहितं वनमालया द्विचक्रं स्फुटम् अत्यन्तं ज्ञेयं दामोदर अभिधं मध्यमं वर्तुल आकारं द्विचक्रं बाणविक्षतं रणराम अभिधं ज्ञेयं शरतोणसमन्वितं मध्यमं चक्रं च छत्रभूषणभूषितं राजराजेश्वरं ज्ञेयं राजसम्पत्प्रदं नृणां द्विसप्तचक्रं स्थूलं च नवनीरदसुप्रभम् अनन्त आख्यं च विज्ञेयं चतुर्वर्गफलप्रदं चक्र आकारं द्विचक्रं च सश्रीकं जलदप्रभं सगोष्पदं मध्यमं च विज्ञेयं मधुसूदनं सुदर्शनं च एकचक्रं गुप्तचक्रं गदाधरं द्विचक्रं हयवक्त्राभं हयग्रीवं प्रकीर्तितम् अतीव विस्तृत हास्यं च द्विचक्रं विकटं सति नरसिंहं सुविज्ञेयं सद्यः वैराग्यदं नृणां द्विचक्रं विस्तृत हास्यं च वनमालासमन्वितं लक्ष्मीनृसिंहं विज्ञेयं गृहिणां च सुखप्रदं द्वारदेशे द्विचक्रं च सश्रीकं च समं स्फुटं वासुदेवं तु विज्ञेयं सर्वकामफलप्रदं प्रद्युम्नं सूक्ष्मचक्रं च नवीननीरदप्रभं सुशिरश्छिद्रबहुलं गृहिणां च सुखप्रदं द्वे चक्रे च एकलग्ने च पृष्ठं यत्र तु पुष्कलम् संकर्षणं सुविज्ञेयं सुखदं गृहिणां सदा अनिरुद्धं तु पीत आभं वर्तुलं च अतिशोभनं सुखप्रदं गृहस्थानां प्रवदन्ति मनीषिणः शालग्रामशिला यत्र तत्र सन्निहितः हरिः तत्र एव लक्ष्मीः वसति सर्वतीर्थसमन्विता यानि कानि च पापानि ब्रह्महत्यादिकानि च तानि सर्वाणि नश्यन्ति शालग्रामशिला अर्चनात् छत्र आकारे भवेत् राज्यं वर्तुले च महाश्रियः दुःखञ्च शकट आकारे शूल अग्रे मरणं ध्रुवं विकृत आस्ये च दारिद्र्यं पिङ्गळे हानिः एव च भग्नचक्रे भवेद्व्याधिः विदीर्णे मरणं ध्रुवं व्रतं दानं प्रतिष्ठा च श्राद्धं च देवपूजनं शालग्रामस्य सान्निध्यात् प्रशस्तं तद्भवेत् इति स स्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः सर्वयज्ञेषु तीर्थेषु व्रतेषु च तपस्सु च पाठे चतुर्णां वेदानां तपसां कारणे सति तत्पुण्यं लभते नूनं शालग्रामशिला अर्चनात् शालग्रामशिलातोयैः यः अभिषेकं सदाचरेत् सर्वदानेषु यत्पुण्यं प्रदक्षिणं भुवः यथा शालग्रामशिलातोयं नित्यं भुङ्क्ते च यो नरः सुर ईप्सितं प्रसादं च लभते न अत्र संशयः तस्य स्पर्शं च वाञ्छन्ति तीर्थानि निखिलानि च जीवन्मुक्तः महापूतः अपि अन्ते याति हरेः पदं तत्र एव हरिणा सार्धम् असंख्यं प्राकृतं लयं यास्यति एव हि दास्ये च नियुक्तः दास्यकर्मणि यानि कानि च पापानि ब्रह्महत्यासमानि च तं दृष्ट्वा च पलायन्ते वैनतेयात् इव उरगाः तत्पादरजसा देवी सद्यः पूता वसुन्धरा पुंसां लक्ष्यं तत्पितॄणां निस्तरेत्
तस्य जन्मतः शालग्रामशिलातोऽयं मृत्युकाले च यो लभेत् सर्वपापविनिर्मुक्तः विष्णुलोकं च गच्छति निर्वाणमुक्तिं लभते कर्मभोगात् प्रमुच्यते विष्णोः पदे प्रलीनश्च भविष्यति न संशयः शालग्रामशिलां धृत्वा मिथ्यावाक्यं वदेतु यः स याति कुम्भीपाके स यावद्वै ब्रह्मणः वयः शालग्रामशिलां धृत्वा स्वीकारं यो न पालयेत् स प्रयाति असिपत्रं च लक्षमन्वन्तर अवधिः तुलसीपत्रविच्छेदं शालग्रामे करोति यः तस्य जन्मान्तरेकान्ते स्त्रीविच्छेदः भविष्यति तुलसीपत्रविच्छेदं शङ्के योगी करोति च भार्याहीनः भवेत् सः अपि रोगी च सप्तजन्मसु शालग्रामं च तुलसीं शङ्खं च एकत्र एव च यः रक्षति महाज्ञानी स भवेत् श्रीहरेः प्रियः सकृदेव हि यः यस्यां वीर्य आधानं करोति च तद्विच्छेदे तस्य दुःखं भवेदेव परस्परं त्वं प्रिया शङ्खचूडस्य च एकमन्वन्तर अवधि शङ्खेन सार्धं त्वद्भेदः केवलं दुःखदः तथा इत्युक्त्वा श्रीहरिः तां च विरराम च नारद सा च देहं परित्यज्य दिव्यरूपं विधाय च यथा श्रीश्च तथा सा च अपि उवास हरिवक्षसि सह जगाम तया सार्धं वैकुण्ठं कमलापतिः लक्ष्मीः सरस्वती गंगा तुलसी चापि नारद हरेः प्रियाः चतस्रश्च बभूवुः ईश्वरस्य च सद्यः तद्देहजाता च बभूव गण्डकी नदी ईश्वरः सः अपि शैलश्च तत्तीरे पुण्यदः नृणां कुर्वन्ति तत्र कीटाश्च शिलां बहुविधां मुने जले पतन्ति यायाश्च फलदाः ताश्च निश्चितम् स्थूलस्थाः पिङ्गळाज्ञेयाः च उपतापात् रवेः इति एवं कथितं सर्वं किं भूयः श्रोतुमिच्छसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रसंहितायां नवमस्कन्धे नारायणनारदसंवादे तुलसीमाहात्म्येन सह शालग्राममहत्त्ववर्णनं नाम चतुर्विंशोऽध्यायः सर्वं जगदम्बार्पणमस्तु अथ पञ्चविंशोऽध्यायः नारद उवाच तुलसी च यदा पूजा कृता नारायणप्रिया अस्याः पूजाविधानं च स्तोत्रं च वद साम्प्रतं केन पूजा कृता केन स्तुता प्रथमतः मुने तत्र पूज्या सा बभूव केन वा वद माम् अहो सूत उवाच नारदस्य वचः श्रुत्वा प्रकस्य मुनिपुङ्गवः कथां कथितुमारेभे पुण्यां पापकरां परां श्रीनारायण उवाच हरिः सम्पूज्य तुलसीं रेमे च रमया सह रमा समान सौभाग्यां चकार गौरवेण च सेहे च लक्ष्मीः गंगा च तस्याश्च नवसंगमं सौभाग्यगौरवं कोपात्ते न सेहे सरस्वती सा तां जगान कलहे मानिनी हरिसन्निधौ क्रीडया च अपमानेन सा अंतर्दानं चकारः सर्वसिद्धेश्वरी देवी ज्ञानिनां सिद्धियोगिनी जगाम अदर्शनं कोपात् सर्वत्र च हरेः अहो हरिः न दृष्ट्वा तुलसी बोधयित्वा सरस्वती तद् अनुज्ञां गृहीत्वा च जगाम तुलसीवनम् तत्र गत्वा च सुस्नातः हरिः स तुलसीं सतीं पूजयामास तां ध्यात्वा स्तोत्रं भक्त्या चकारः लक्ष्मीमाया कामवाणी बीजपूर्वं दशाक्षरं वृन्दावनी इति ज्ञे अन्तं च वह्निजाया अन्तमेव च अनेन कल्पतरुणा मन्त्रराजेन नारद पूजयेत्यः विधानेन सर्वसिद्धिं लभेत् ध्रुवम् घृतदीपेन धूपेन सिन्दूरचन्दनेन च नैवेद्येन च पुष्पेण च उपचारेण नारद हरिस्तोत्रेण तुष्टा सा च आविर्भूता महीरुहात् प्रसन्नाचरण अम्बोजे जगाम शरणं शुभा वरं तस्यै ददौ विष्णुः सर्वपूजा भवेः इति अहं त्वां धारयिष्यामि सुरूपां मूर्ध्नि वक्षसि
सर्वे त्वां धारयिष्यन्ति स्वमूर्ध्नि च सुरादयः इत्युक्त्वा तां गृहीत्वा च प्रययौ स्व आलयं विभुः। नारद उवाच किं ध्यानं स्तवनं किं वा पूजाविधानकं तुलस्याः च महाभाग तन्मे व्याख्यातुमर्हसि। श्रीनारायण उवाच अन्तर्हितायां तस्यां च हरिः वृन्दावने तदा तस्याः चक्रे स्तुतिं गत्वा तुलसीं विरहातुरः। श्रीभगवानुवाच वृन्दरूपाश्च वृक्षाश्च यदा एकत्र भवन्ति च विदुः बुधाः तेन वृन्दां मत्प्रियां तां भजामि अहम्। पुरा बभूव या देवी तु आदौ वृन्दावने वने तेन वृन्दावनी ख्याता सौभाग्यां तां भजाम्यहम्। असङ्ख्येषु च विश्वेषु पूजिताया निरन्तरं तेन विश्वपूजिता आख्यां पूजितां च भजाम्यहम्। असङ्ख्यानि च विश्वानि पवित्राणि त्वया सदा तां विश्वपावनीं देवीं विरहेण स्मरामि अहं। देवानतुष्टाः पुष्पाणां समूहेन यया विना तां पुष्पसारां शुद्धां च द्रष्टुमिच्छामि शोकतः। विश्वे यत्प्राप्तिमात्रेण भक्त आनन्दः भवेत् ध्रुवं नन्दिनी तेन विख्याता सा प्रीता भवतात् इह। यस्या देव्याः तुला नास्ति विश्वेषु निखिलेषु च तुलसी तेन विख्याता तां यामि शरणं प्रियां। कृष्णजीवनरूपा सा शश्वत्प्रियतमा सती तेन कृष्णजीविनी सा मे रक्षतु जीवनम्। इत्येवं स्तवनं कृत्वा तस्थौ तत्र रमापतिः ददर्श तुलसीं साक्षात् पादपद्मनतां सतीं रुदतीम् अवमानेन मानिनीं मानपूजितां प्रियां दृष्ट्वा प्रियः शीघ्रं वासयामास वक्षसि। भारती आज्ञां गृहीत्वा च स्व आलयं च ययौ हरिः। भारत्या सह तत्प्रीतिं कारयामास सत्वरं। वरं विष्णुः ददौ तस्यै सर्वपूजा भवेः इति। शिरोधार्या च सर्वेषां वन्द्या मान्या ममेति च। विष्णोः वरेण सा देवी परितुष्टा बभूव च। सरस्वती ताम् आकृष्य वासयामास सन्निधौ। लक्ष्मी गंगा सरसा सस्मिता च तां सम् आकृष्य नारद गृहं प्रवेशयामास विनयेन सतीं तदा। वृन्दावनी विश्वपूजिता विश्वपावनी पुष्पसारा नन्दिनी च तुलसी कृष्णजीवनी। एतत् नाम अष्टकं चैव स्तोत्रं नामार्थसंयुतं यः पठेत्तां च सम्पूज्य सः अश्वमेधफलं लभेत्। कार्तिक्यां पूर्णिमायां च तुलस्या जन्ममङ्गलं तत्र तस्याः च पूजा च विहिता हरिणा पुरा। तस्यां यः पूजयेत्तां च भक्त्या वै विश्वपाविनीं सर्वपापाद्विनिर्मुक्तः विष्णुलोकं स गच्छति। कार्तिके तुलसीपत्रं यः ददाति च विष्णवे गवाम् अयुतदानस्य फलं प्राप्नोति निश्चितम्। अपुत्रः लभते पुत्रं प्रियाहीनः लभेत् प्रियां बन्धुहीनः लभेत् बन्धून् स्तोत्रश्रवणमात्रतः। रोगी प्रमुच्यते रोगात् बद्धः मुच्यते बन्धनात् भयात् मुच्येत भीदस्तु पापात् मुच्येत पातकी। इत्येवं कथितं स्तोत्रं ध्यानं पूजाविधिं शृणु। त्वमेव वेदे जानासि कण्वशाकोक्तमेव च। तद्वृक्षे पूजयेत्तां च भक्त्या च आवाहनं विना तां ध्यात्वा च उपचारेण ध्यानं पातकनाशनं। तुलसीं पुष्पसारां च सतीं पूतां मनोहरां कृतपाप इद्मदाहाय ज्वलद् अग्निशिखा उपमां। पुण्येषु तुलना यस्याः नास्ति वेदेषु भाषितं। पवित्ररूपा सर्वासु तुलसी सा च कीर्तिता। क्षीरोधार्या च सर्वेषां ईप्सिता विश्वपावनी। जीवन्मुक्तां मुक्तिदां च भजेतां हरिभक्तिदाम्। इति ध्यात्वा च सम्पूज्य स्तुत्वा च प्रणमेत् सुधीः। उक्तं तुलसी उपाख्यानं किं भूयः श्रोतुमिच्छसि। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे तुलसी पूजाविधिवर्णनं नाम पञ्चविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।
अथ षड्विंशोऽध्यायः। नारद उवाच तुलसी उपाख्यानम् इदं श्रुतं च अतिसुदोपमं। ततः सावित्री उपाख्यानं तन्मे व्याख्यातुमर्हसि। पुरा केन समुद्भूता सा श्रुता च श्रुतेः प्रसूः। केन वा पूजिता लोके प्रथमे कैः च वा परे। श्रीनारायण उवाच ब्रह्मणा वेदजननी प्रथमे पूजिता मुने, द्वितीये च वेदगणैः, तत्पश्चात् विदुषां गणैः, तथा च अश्वपतिः भूपः पूजयामास भारते। तत्पश्चात् पूजयामासुः वर्णाः चत्वार एव च। नारद उवाच को वा सः अश्वपतिः ब्रह्मन्, केन वा तेन पूजिता, सर्वपूज्या च सा देवी, प्रथमे कैश्च वा परे। श्रीनारायण उवाच मद्रदेशे महाराजः बभूव अश्वपतिः मुने, वैरिणां बलहर्ता च मित्राणां दुःखनाशनः आसीत्। तस्य महाराज्ञी महिषी धर्मचारिणी मालती इति आख्याता। यथा लक्ष्मीः गदाभृतः सा च राज्ञी च वन्द्या च वसिष्ठस्य उपदेशतः चकार आराधनं भक्त्या सावित्र्याश्चैव नारद। प्रत्यादेशं न सा प्राप्ता महिषी न ददर्शताम्। गृहं जगाम दुःखार्ता हृदयेन विदूयता। राजा तां दुःखितां दृष्ट्वा बोधयित्वा नयेन वै सावित्र्याः तपसे भक्त्या जगाम पुष्करं। तथा तपश्चकार तत्रैव संयतः शतवत्सरं न ददर्शश्च सावित्र्याः प्रत्यादेशः बभूव च। शुश्राव आकाशवाणीं च नृपेन्द्रश्च आशरीरिणीं, गायत्र्याः दशलक्षं च जपं त्वं कुरु नारद। एतस्मिन् अन्तरे तत्र आजगाम पराशरः, प्रणनाम ततस्तं च मुनिः नृपम् उवाच च। मुनिरुवाच सकृज्जपश्च गायत्र्याः पापं दिनभवं हरेत्। दशवारं जपेन एव नश्येत् पापं दिवानिशं, शतवारं जपश्चैव पापं मास अर्जितं हरेत्। सहस्रदा जपश्चैव कल्मषं वत्सर अर्जितं। लक्षः जन्म कृतं पापं दशलक्षः अन्यजन्मजं, सर्वजन्मकृतं पापं शतलक्षात् विनश्यति। करोति मुक्तिं विप्राणां जपः दशगुणः। ततः करं सर्पफणाकारं कृत्वा तद् रन्ध्रमुद्रितम् आनम्रमूर्धम् अचलं प्रजपेत्। प्राङ्मुखः द्विजः अनामिका मध्यदेशात् अधः अवामकरेण च तर्जनी मूलपर्यन्तं जपस्य एवं क्रमः करे। श्वेतपङ्कजबीजानां स्फटिकानां च संस्कृतां कृत्वा वैमालिकां राजन् जपे तीर्थे सुरालये संस्थाप्य मालाम् अश्वत्थपत्रे पद्मे च संयतः कृत्वा गोरोचन आक्तां च गायत्र्या स्नापयेत् सुधीः। गायत्री शतकं तस्यां जपे च विधिपूर्वकम्, अथवा पञ्चगव्येन स्नात्वा मालां सुसंस्कृताम्, अथ गङ्गा उदकेन एव स्नात्वा वा अतिसुसंस्कृताम्। एवं क्रमेण राजर्षे दशलक्षं जपं कुरु, साक्षात् द्रक्ष्यसि सावित्रीं त्रिजन्म पातकक्षयात्। नित्यं सन्ध्यां च हे राजन् करिष्यसि दिने दिने, मध्याह्ने चापि सायाह्ने प्रातः एव शुचिः सदा। सन्ध्याहीनः अशुचिः नित्यम् अनर्हः स्वकर्मसु, यद् अह्ना कुरुते कर्म न तस्य फलभाग भवेत्। न उपतिष्ठति यः पूर्वां, न उपास्ते यस्तु पश्चिमां, स शूद्रवत् बहिष्कार्यः सर्वस्मात् द्विजकर्मणः। यावज्जीवनपर्यन्तं त्रिसन्ध्यां यः करोति च स च सूर्यसमः विप्रः तेजसा तपसा सदा। तत्पादपद्मरजसा सद्यः पूता वसुन्धरा, जीवन्मुक्तः स तेजस्वी सन्ध्यापूतः हि यः द्विजः। तीर्थानि च पवित्राणि तस्य संस्पर्शमात्रतः, ततः पापानि यान्ति एव वैनतेयाद् इव उरगाः।
न गृह्णन्ति सुराः पूजां पितरः पिण्डतर्पणं स्वेच्छया च द्विजातेश द्विसन्ध्यारहितस्य च मूलप्रकृति अभक्तः यः तन्मन्त्रस्य अपि अनर्चकः तद् उत्सवविहीनश्च विषहीनः यथा उरगः विष्णुमन्त्रविहीनश्च त्रिसन्ध्यारहितः द्विजः एकादशीविहीनश्च विषहीनः यथा उरगः हरेः अनैवेद्यभोजी दावकः वृषवाहकः शूद्र अन्नभोजी यः विप्रः विषहीनः यथा उरगः शूद्राणां शवदाही यः स विप्रः वृषलीपतिः शूद्राणां सूपकारश्च विषहीनः यथा उरगः शूद्राणां च प्रतिग्राही शूद्रयाजी च यः द्विजः मसिजीवी असिजीवी विषहीनः यथा उरगः यः कन्याविक्रयी विप्रः यः हरेः नाम विक्रयी यः विप्रः अवीर अन्नभोजी ऋतुस्नाथ अन्नभोजकः भगजीवी बार्दुषिकः विषहीनः यथा उरगः यः विद्याविक्रयी विप्रः विषहीनः यथा उरगः सूर्योदये स्वपेत् यः हि मत्स्यभोजी च योद्विजः शिवापूजादिरहितः विषहीनः यथा उरगः इत्युक्त्वाश्च मुनिश्रेष्ठः सर्वपूजा विधिक्रमं तम् उवाच स सावित्र्या ध्यानादिकम् अभीप्सितं दत्त्वा सर्वं नृपेन्द्राय ययौ च स्व आश्रमे मुने राजा सम्पूज्य सावित्रीं ददर्श वरमाप च नारद उवाच किं वा ध्यानं च सावित्र्याः किं वा पूजाविधानकं स्तोत्रं मन्त्रं च किं दत्त्वा प्रययौ च स पराशरः नृपः केन विधानेन सम्पूज्य श्रुतिमातरं वरं च कं वा सम्प्राप्य सम्पूज्य तु विधानतः तत्सर्वं श्रोतुमिच्छामि सावित्र्याः परमं महत् रहस्य अतिरहस्यं च श्रुतिसिद्धं समासतः श्रीनारायण उवाच ज्येष्ठकृष्णत्रयोदश्यां शुद्धकाले च यत्नतः व्रतमेव चतुर्दश्यां व्रती भक्त्या समाचरेत् व्रतं चतुर्दश अब्दं च द्विसप्तफलसंयुतं दत्त्वा द्विसप्तनैवेद्यं पुष्पधूपादिकं चरेत् वस्त्रं यज्ञोपवीतं च भोजनं विधिपूर्वकं संस्थाप्य मङ्गलघटं फलशाखासमन्वितं गणेशं च दिनेशं च वह्निं विष्णुं शिवं शिवां सम्पूज्य पूजयेत् इष्टं घटे आवाहिते द्विजः शृणु ध्यानं च सावित्र्याः च उक्तं माद्यं दिने यच्छयत् स्तोत्रं पूजाविधानं च मन्त्रं च सर्वकामदं तप्तकाञ्चनवर्णाभां ज्वलन्तीं ब्रह्मतेजसा ग्रीष्ममध्याह्नमार्ताण्ड संमितप्रभाम् ईषद्हास्य प्रसन्न आस्यां रत्नभूषणभूषितां वह्निशुद्ध अंशुक आधानां भक्त अनुग्रह विग्रहां सुखदां मुक्तिदां शान्तां कान्तां च जगतां विदेहे सर्वसम्पत्स्वरूपां च प्रदात्रीं सर्वसम्पदां वेद अधिष्ठातृदेवीं च वेदशास्त्रस्वरूपिणीं वेदबीजस्वरूपां च भजेतां वेदमातरं ध्यात्वा ध्यानेन नैवेद्यं दत्त्वा पाणिं स्वमूर्धनि पुनः ध्यात्वा घटे भक्त्या देवीम् आवाहयेत् व्रती दत्त्वा षोडश उपचारं वेदोक्तं मन्त्रपूर्वकं सम्पूज्य स्तुत्वा प्रणमेत् देवदेवीं विधानतः आसनं पाद्यमर्घ्यं च स्नानीयं च अनुलेपनं धूपं दीपं च नैवेद्यं ताम्बूलं शीतलं जलं वसनं भूषणं माल्यं गन्धम् आचमनीयकं मनोहरं सुतल्पं च देयानि एतानि षोडश दारुसारविकारं च हेमादिनिर्मितं च वा देव आधारं पुण्यदं च मया तुभ्यं निवेदितं तीर्थ उदकं च पाद्यं च पुण्यदं प्रीतिदं महत् पूजा अङ्गभूतं शुद्धं च मया तुभ्यं निवेदितं पवित्ररूपम् अर्घ्यं च दूर्वा पुष्पदलान्वितं पुण्यदं
शङ्कतोयाक्तं मया तुभ्यं निवेदितं सुगन्धं गन्धतोयं च स्नेहं सौगन्धकारकं मया निवेदितं भक्त्या स्नानीयं प्रतिगृह्यताम् गन्धद्रव्य उद्भवं पुण्यं प्रीतिदं दिव्यगन्धदं मया निवेदितं भक्त्या गन्धतोयं तव अम्बिके सर्वमङ्गलरूपं च सर्वं च मङ्गलप्रदं पुण्यदं च सुधूपं तं गृहाण परमेश्वरी सुगन्धयुक्तं सुखदं मया तुभ्यं निवेदितं जगतां दर्शनार्थाय प्रदीपं दीप्तिकारकम् अन्धकारध्वंसबीजं च मया तुभ्यं निवेदितं तुष्टिदं पुष्टिदं चैव प्रीतिदं क्षुत् विनाशनं पुण्यदं स्वादुरूपं च नैवेद्यं प्रतिगृह्यतां ताम्बूलप्रवरं रम्यं कर्पूरादिसुवासितं तुष्टिदं पुष्टिदं चैव मया तुभ्यं निवेदितं सुशीतलं वारी शीतं पिपासानाशकारणं जगदां जीवनरूपं च जीवनं प्रतिगृह्यताम् देहशोभास्वरूपं च सभाशोभाविवर्धनं कार्पासजं च कृमिजं वसनं प्रतिगृह्यतां काञ्चनादिविनिर्माणं श्रीकरं श्रीयुतं सदा सुखदं पुण्यदं रत्नभूषणं प्रतिगृह्यतां नानावृक्षसमुद्भूतं नानारूपसमन्वितं फलस्वरूपं फलदं फलं च प्रतिगृह्यताम् सर्वमङ्गलरूपं च सर्वमङ्गलमङ्गलं नानापुष्पविनिर्माणं बहुशोभासमन्वितं प्रीतिदं पुण्यदं चैव माल्यं च प्रतिगृह्यतां पुण्यदं च सुगन्धाढ्यं गन्धं च देवी गृह्यतां सिन्दूरं च वरं रम्यं बालशोभाविवर्धनं भूषणानां च प्रवरं सिन्दूरं प्रतिगृह्यतां विशुद्धं ग्रन्थिसंयुक्तं पुण्यसूत्रविनिर्मितं पवित्रं वेदमन्त्रेण यज्ञसूत्रं च गृह्यतां द्रव्याणि एतानि मूलेन दत्त्वा स्तोत्रं पठेत् सुधीः ततो विप्राय भक्त्या च वृति दद्याच्च दक्षिणां सावित्री इति चतुर्थ्यन्तं वह्निजायान्तमेव च लक्ष्मीमाया कामपूर्वं मन्त्रम् अष्टाक्षरं विदुः माद्यन्दिन उक्तं स्तोत्रं च सर्वकामफलप्रदं विप्रजीवनरूपं च निबोध कथयामि ते कृष्णेन दत्तां सावित्रीं गोलोके ब्रह्मणे पुरा न आयाति सा तेन सार्धं ब्रह्मलोके च नारद ब्रह्मा कृष्ण आज्ञया भक्त्या तुष्टाव वेदमातरम् तदा सा परितुष्टा च ब्रह्माणं चकमे पथिं ब्रह्मा उवाच सच्चिदानन्दरूपे त्वं मूलप्रकृतिरूपिणी हिरण्यगर्भरूपे त्वं प्रसन्ना भवसुन्दरी तेजस्वरूपे परमे परमानन्दरूपिणी द्विजातीनां जातिरूपे प्रसन्ना भवसुन्दरी नित्ये नित्यप्रिये देवी नित्यानन्दस्वरूपिणी सर्वमङ्गलरूपे च प्रसन्ना भवसुन्दरी सर्वस्वरूपे विप्राणां मन्त्रसारे परात्परे सुखदे मोक्षदे देवी प्रसन्ना भवसुन्दरी विप्रपाप इद्मदाहाय ज्वलद अग्निशिकोपमे ब्रह्मतेजप्रदे देवी प्रसन्ना भवसुन्दरी कायेन मनसा वाचा यत्पापं कुरुते नरः त्वत्स्मरणमात्रेण भस्मीभूतं भविष्यति इत्युक्त्वा जगतां दाता तस्थौ तत्रैव संसदि सावित्री ब्रह्मणा सार्धं ब्रह्मलोकं जगामसा अनेन स्तवराजेन संस्तूय अश्वपतिः नृपः ददर्श तां च सावित्रीं वरं प्राप मनोगतं स्तवराजम् इमं पुण्यं सन्ध्यां कृत्वा च यपठेत् पाठे चतुर्णां वेदानां यत्फलं लभते च तत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे सावित्री पूजाविधिकथनं नाम षड्विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तविंशोऽध्यायः। श्रीनारायण उवाच स्तुत्वा अनेन सह अश्वपतिः सम्पूज्य विधिपूर्वकं ददर्श तत्र तां देवीं सहस्र अर्कसमप्रभाम् उवाच सा च राजानं प्रसन्ना सस्मिता सती यथा माता स्वपुत्रं च द्योतयन्ती दिशस्त्विषा। सावित्री उवाच जानामि अहं महाराज यत्ते मनसि वाञ्छितं तव पत्न्याश्च सर्वं दास्यामि निश्चितं साध्वी कन्याभिलाषं च करोति तव कामिनी
त्वं प्रार्थयसि पुत्रं च भविष्यति क्रमेण च इत्युक्त्वा सा तदा देवी ब्रह्मलोकं जगामः राजा जगाम स्वगृहं तत्कन्या आदौ बभूवः आराधनाच्च सावित्र्याः बभूव कमलापरा सावित्री इति च तन्नाम चकार अश्वपतिः नृपः कालेन सा वर्धमाना बभूव च दिने दिने रूपयौवनसम्पन्ना शुक्ले चन्द्रकलायता सा वरं वरयामास द्युमत्सेनात्मजं तदा सत्यवन्तं सत्यशीलं नानागुणसमन्वितं राजा तस्मै ददौ तां च रत्नभूषणभूषितां सोऽपि सार्धं कौतुकेन तां गृहीत्वा गृहं ययौ स च संवत्सरे अतीते सत्यवान् सत्यविक्रमः जगाम फलकाष्ठार्थं प्रकर्षं पितुराज्ञया जगाम साध्वी तत्पश्चात् सावित्री दैवयोगतः निपत्य वृक्षात् दैवेन प्राणान् तत्याज सत्यवान् यमः तं पुरुषं दृष्ट्वा बद्ध्वा अङ्गुष्ठसमं मुने गृहीत्वा गमनं चक्रे तत्पश्चात् प्रययौ सती पश्चात् तां सुदतीं दृष्ट्वा यमः संयमिनीपतिः उवाच मधुरं साध्वीं साधूनां प्रवरः महान् धर्मराज उवाच अहो क्व यासि सावित्री गृहीत्वा मानुषीं तनिं यदि यास्यसि कान्तेन सार्धं देहं तदा त्यज गन्तुं मर्त्यः न शक्नोति गृहीत्वा पाञ्चभौतिकं देहं च मम लोकं च नश्वरं नश्वरः सदा भर्तुः ते पूर्णकालो वै बभूव भारते सति स्वकर्मफलभोगार्थं सत्यवान् याति मद्गृहं कर्मणा जायते जन्तुः कर्मेण एव प्रलीयते सुखं दुःखं भयं शोकः कर्मणा एव प्रणीयते कर्मणा इन्द्रः भवेत् जीवः ब्रह्मपुत्रः स्वकर्मणा हरेः दासः जन्मादिरहितः भवेत् स्वकर्मणा सर्वसिद्धिम् अमरत्वं लभेत् ध्रुवं लभेत् स्वकर्मणा विष्णोः सालोक्यादिचतुष्टयं सुरत्वं च मनुत्वं च राजेन्द्रत्वं लभेत् नरः कर्मणा च शिवत्वं च गणेशत्वं तथैव च कर्मणा च मुनीन्द्रत्वं तपस्वित्वं स्वकर्मणा क्षत्रियत्वं वैश्यत्वं च कर्मणा एव च म्लेच्छत्वं लभते न अत्र संशयः स्वकर्मणा जङ्गमत्वं शैलत्वं च कर्मणा राक्षसत्वं च किन्नरत्वं कर्मणा एव आधिपत्यं च वृक्षत्वं च कर्मणा एव पशुत्वं च वनजीवी कर्मणा क्षुद्रजन्तुत्वं कृमित्वं च स्वकर्मणा दैतेयत्वं दानवत्वं असुरत्वं स्वकर्मणा इत्येतदुक्त्वा सावित्रीं विरराम स वै यमः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे सावित्री उपाख्याने यम सावित्री संवादवर्णनं नाम सप्तविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टाविंशोऽध्यायः। श्रीनारायण उवाच यमस्य वचनं श्रुत्वा सावित्री च पतिव्रता तुष्टाव परया भक्त्या तम् उवाच मनस्विनी। सावित्री उवाच किं कर्म तद्भवेत् केन को वा तद्हेतुः एव च को वा देही च देहः कः को वा अत्र कर्मकारकः किं वा ज्ञानं च बुद्धिः का को वा प्राणः शरीरिणां कानि इन्द्रियाणि किं तेषां लक्षणं देवताश्च काः भोक्ता भोजयिता को वा भोगश्च निष्कृतिः को जीवः परमात्मा कः तन्मे व्याख्यातुमर्हसि। धर्म उवाच वेदप्रणीतः धर्मः कर्म यन्मङ्गलं परम् अवैदिकं तु यत्कर्म तदेव अशुभमेव च अहैतुकी देवसेवा संकल्परहिता सती कर्म निर्मूलरूपा च सा एव परभक्तिदा। को वा कर्मफलं भुङ्क्ते को वा निर्लिप्त एव च ब्रह्मभक्तः यो नरश्च स च मुक्तः श्रुतः श्रुतौ जन्म मृत्यु जरा व्याधि शोक भीति विवर्जितः भक्तिश्च द्विविधा साध्वी श्रुति उक्ता सर्वसम्मता निर्वाणपददात्री च हरिरूपप्रदानृणां हरिरूपस्वरूपां च भक्तिं वाञ्छन्ति वैष्णवाः।
अन्ये निर्वाणमिच्छन्ति योगिनः ब्रह्मवित्तमाः कर्मणः बीजरूपश्च सततं तत्फलप्रदः कर्मरूपश्च भगवान् परमात्मा प्रकृतिः परा सः अपि तद् हेतुरूपश्च देहः नश्वर एव च पृथ्वी वायुः आकाशः जलं तेजः तथैव च एतानि सूत्ररूपाणि सृष्टिरूपविदौ सतः कर्मकर्ता च देही च आत्मा भोजयिता सदा भोगः विभवभेदश्च निष्कृतिः मुक्तिरेव च सदसद् भवेत् बीजं च ज्ञानं नानाविधं भवेत् विषयाणां विभागानां भेदी बीजं च कीर्तितम् बुद्धिः विवेचना सा च ज्ञानबीजं श्रुतौ श्रुतं वायुवेदाश्च प्राणाश्च बलरूपाश्च देहिनाम् इन्द्रियाणां च प्रवरम् ईश्वर अंशम् अनूहकं प्रेरकं कर्मणां चैव दुर्निवार्यं च देहिनाम् अनिरूप्यम् अदृश्यं च ज्ञानभेदः मनस्मृतं लोचनं श्रवणं घ्राणं त्वक्च रसनम् इन्द्रियम् अङ्गिनाम् अङ्गरूपं च प्रेरकं सर्वकर्मणां रिपुरूपं मित्ररूपं सुखरूपं च दुःखदम् सूर्यः वायुश्च पृथिवी ब्रह्माद्याः देवताः स्मृताः प्राणदेहादिभृत् यो हि स जीवः परिकीर्तितः परमं व्यापकं ब्रह्म निर्गुणः प्रकृतेः परः कारणं कारणानां च परमात्मा स उच्यते इत्येवं कथितं सर्वं त्वया पृष्टं यथा आगमं ज्ञानिनां ज्ञानरूपं च गच्छ वत्से यथा सुखं सावित्री उवाच त्यक्त्वा क्व यामि कान्तं वा त्वां वा ज्ञान अर्णवं ध्रुवं यद्यत् करोमि प्रश्नं च तद् भवान् वक्तुमर्हति कां योनिं याति जीवः कर्मणा केन वा पुनः केन वा कर्मणा स्वर्गं केन वा नरकं पितः केन वा कर्मणा मुक्तिः केन भक्तिः भवेत् गुरौ केन वा कर्मणा योगी रोगी वा केन कर्मणा केन वा दीर्घजीवी च केन अल्पायुश्च कर्मणा केन वा कर्मणा दुःखी सुखी वा केन कर्मणा अङ्गहीनश्च काणश्च बधिरः केन कर्मणा अन्धः वा पङ्गुरपि वा प्रमत्तः केन कर्मणा क्षिप्तः अतिलुब्धकः चौरः केन वा कर्मणा भवेत् केन सिद्धिम् अवाप्नोति सालोक्यादिचतुष्टयं केन वा ब्राह्मणत्वं च तपस्वित्वं च केन वा स्वर्गभोगादिकं केन वैकुण्ठं केन कर्मणा गोलोकं केन वा ब्रह्मन् सर्वोत्कृष्टं निरामयं नरकः वा कतिविधः किं संख्यः नाम किं च वा को वा कं नरकं याति कियन्तं तेषु तिष्ठति पापिनां कर्मणा केन कः वा व्याधिः प्रजायते यद्यत् प्रियं मया पृष्टं तन्मे व्याख्यातुमर्हसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायणनारदसंवादे सावित्री उपाख्याने यम सावित्री संवादवर्णनं नाम अष्टाविंशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ एकोनत्रिंशोऽध्यायः श्रीनारायण उवाच सावित्री वचनं श्रुत्वा जगाम विस्मयं यमः प्रहस्य वक्तुम् आरेभे कर्मपाकं तु जीविनां धर्म उवाच कन्या 12 वर्षीया वत्से त्वं वयसा अधुना ज्ञानं ते पूर्वविदुषां ज्ञानिनां योगिनां परं सावित्री वरदानेन त्वं सावित्री कला सती प्राप्ता पुरा भूभृता च तपसा तत्समासुते यथा श्रीः श्रीपतेः क्रोडे भवानी च भव उरसी यथा अदितिः कश्यपे च यथा अहल्या च गौतमे यथा शची महेन्द्रे च यथा चन्द्रे च रोहिणी यथा रतिः कामदेवे यथा स्वाहा हुताशने यथा स्वदा च पितृषु यथा सन्ध्या दिवाकरे वरुणानि च वरुणे यज्ञे च दक्षिणा यथा वराहे पृथिवी देवसेना च कार्तिके सौभाग्या सुप्रिया त्वं च तथा सत्यवतः प्रिये अयं तुभ्यं वरः दत्तः अपि अपरं च यथा ईप्सितं वृणुदेवी महाभागे ददामि सकल ईप्सितं सावित्री उवाच सत्यवत औरसानां पुत्राणां शतकं मम भविष्यति महाभाग वरं एतत् मद् ईप्सितं मत्पितुः पुत्रशतकं
श्वशुरस्य च चक्षुषि राज्यलाभः भवतु एवं वरम् एतत् मदीप्सितम् अन्ते सत्यवता सार्धं यास्यामि हरिमन्दिरं सम् अतीते लक्षवर्षे देहि इदं मे जगत्प्रभो जीवकर्म विपाकं च श्रोतुं कौतूहलं मम विश्वनिस्तारबीजं च तन्मे व्याख्यातुमर्हसि धर्मराज उवाच भविष्यति महासाध्वी सर्वं मानसिकं तव जीवकर्मविपाकं च कथयामि निशामय शुभानाम् अशुभानां च कर्मणां जन्म भारते पुण्यक्षेत्रे च न अन्यत्र सर्वं च भुञ्जते जनाः सुरा दैत्या दानवाश्च गन्धर्वाः राक्षसादयः नराश्च कर्मजनकाः न सर्वे जीविनः सति विशिष्टजीविनः कर्म भुञ्जते सर्वयोनिषु शुभाशुभं च सर्वत्र स्वर्गेषु नरकेषु च विशेषतः जीविनश्च भ्रमन्ते सर्वयोनिषु शुभाशुभं भुञ्जते च कर्म पूर्व अर्जितं परं शुभेन कर्मणा याति स्वर्लोकादिकम् एव च कर्मणा च अशुभेन एव भ्रमन्ति नरकेषु च कर्म निर्मूलने भक्तिः सा च उक्ता द्विविधासदि निर्वाणरूपा भक्तिश्च ब्रह्मणः प्रकृतेः इह रोगी कुकर्मणा जीवश्च अरोगी शुभकर्मणा दीर्घजीवी च क्षीण आयुः सुखी दुःखी च कर्मणा अन्धादयश्च अङ्गहीनाः कर्मणा कुत्सितेन च सिद्धि आदिकम् अवाप्नोति सर्व उत्कृष्टेन कर्मणा सामान्यं कथितं देवी विशेषं शृणु सुन्दरी सुदुर्लभं सुगोप्यं च पुराणेषु स्मृतिषु अपि दुर्लभा मानुषी जातिः सर्वजातिषु भारते सर्वेभ्यः ब्राह्मणः श्रेष्ठः प्रशस्तः सर्वकर्मसु ब्रह्मनिष्ठः द्विजश्चैव गरीयान् भारते सति निष्कामश्च सकामश्च ब्राह्मणः द्विविधः सति सकामाच्च प्रधानश्च निष्कामः भक्त एव च कर्मभोगी सकामश्च निष्कामः निरुपद्रवः स याति देहं त्यक्त्वा च पदं यत्तत् निरामयं पुनरागमं नास्ति तेषां निष्कामिनां सति सेवन्ते द्विभुजं कृष्णं परमात्मानं ईश्वरं गोलोकं प्रति ते भक्ताः दिव्यरूपविधारिणः स कामिनः वैष्णवाश्च गत्वा वैकुण्ठमेव च भारतं पुनरायान्ति तेषां जन्म द्विजातिषु काले गते च निष्कामा भवन्ति एव क्रमेण च भक्तिं च निर्मलां तेभ्यः दास्यामि निश्चितं पुनः ब्राह्मणाः वैष्णवाश्चैव स कामाः सर्वजन्मसु न तेषां निर्मला बुद्धिः विष्णुभक्तिः विवर्जिताः तीर्थ आश्रिताः द्विजाः ये च तपस्या निरताः सति ते यान्ति ब्रह्मलोकं च पुनरायान्ति भारते स्वधर्मनिरताः ये च तीर्थ अन्यत्र निवासिनः व्रजन्ति ते सत्यलोकं पुनरायान्ति भारते स्वधर्मनिरताः विप्राः सूर्यभक्ताश्च भारते व्रजन्ति ते सूर्यलोकं पुनरायान्ति भारते मूलप्रकृतिभक्ताः ये निष्कामा धर्मचारिणः मणिद्वीपं प्रयान्ति एव पुनरावृत्तिवर्जितम् स्वधर्मे निरताः भक्ताः शैवाः शाक्ताश्च गाणपाः ये ते यान्ति शिवलोकं च पुनरायान्ति भारते ये विप्रा अन्यदेव इज्याः स्वधर्मनिरताः सति ते यान्ति सर्वलोकं च पुनरायान्ति भारते हरिभक्ताश्च निष्कामाः स्वधर्मनिरताः द्विजाः ते च यान्ति हरेः लोकं क्रमात् भक्तिबलात् अहो स्वधर्मरहिता विप्राः देव अन्यसेवनाः सदा भ्रष्टाचाराश्च कामाश्च ते यान्ति नरकं ध्रुवं स्वधर्मनिरताः एव वर्णाः चत्वार एव च भवन्ति एव शुभस्य एव कर्मणः फलभोगिनः स्वकर्मरहिता ये च नरकं यान्ति ते ध्रुवं भारतेन भवन्ति एव कर्मणः फलभोगिनः
स्वधर्मनिरताः एव वर्णाः चत्वार एव च स्वधर्मनिरता विप्राः स्वधर्मनिरताय च कन्यां ददति विप्राय चन्द्रलोकं प्रयान्ति ते वसन्ति तत्र ते साध्वी यावद् इन्द्रः चतुर्दश स अलङ्कृतायाः दानेन द्विगुणं फलमुच्यते सकामाः यान्ति तल्लोकं न निष्कामाश्च साधवः ते प्रयान्ति विष्णुलोकं फलसङ्गातवर्जिताः गव्यं च रजतं स्वर्णं वस्त्रं सर्पिः फलं जलं ये ददति एव विप्रेभ्यः चन्द्रलोकं प्रयान्ति ते वसन्ति ते च तल्लोके यावन्मन्वन्तरं सति शुचिरं वासं कुर्वन्ति तेन ते जनाः ये ददति सुवर्णांश्च गाश्च ताम्रादिकं सति ते यान्ति सूर्यलोकं च शुचये ब्राह्मणाय च वसन्ति ते तत्र लोके वर्षाणाम् अयुतं सति विपुले सुचिरं वासं कुर्वन्ति च निरामयाः ददाति भूमिं विप्रेभ्यः धनानि विपुलानि च स याति विष्णुलोकं च श्वेतद्वीपं मनोहरं तत्र एव निवसति एव यावत् चन्द्रदिवाकरौ विपुले विपुलं वासं करोति पुण्यवान् मुने गृहं ददाति विप्राय ये जना भक्तिपूर्वकं ते यान्ति विष्णुलोकं च सुचिरं सुखदायकं गृहरेणुप्रमाणं च विष्णुलोके महत्तमे विपुले विपुलं वासं कुर्वन्ति मानवाः सति यस्मै च देवाय यः ददाति गृहं नरः स याति तस्य लोकं च रेणुमान अब्दमेव च सौदे चतुर्गुणं पुण्यं देशे शतगुणं फलं सौदे चतुर्गुणं पुण्यं देशे शतगुणं फलं प्रकृष्टे द्विगुणं तस्मात् इति आह कमलोद्भवः यो ददाति तडागं च सर्वपाप अपनुत्तये स याति जनर्लोकं च रेणुमान अब्दमेव च वाप्यां फलं दशगुणं प्राप्नोति मानवः सदा स तु वापि प्रदानेन तडागस्य फलं लभेत् धनुश्चतुस्सहस्रेण धैर्यमानेन निश्चितं न्यूना वा तावती प्रस्थे सा वापि परिकीर्तिता दश वापि समा कन्या यदि पात्रे प्रदीयते दश वापि समा कन्या यदि पात्रे प्रदीयते फलं ददाति द्विगुणं यदि सा अलङ्कृता भवेत् यत्फलं च तडागे च तद् उद्धारे च तत्फलं वाप्याश्च पङ्क उद्धरणे वापि तुल्यफलं भवेत् अश्वत्थवृक्षम् आरोप्य प्रतिष्ठां यः करोति च स प्रयाति तपोलोकं वर्षाणाम् अयुतं सति पुष्प उद्यानं यः ददाति सावित्री सर्वभूतये स वसेत् ध्रुवलोके च वर्षाणाम् अयुतं ध्रुवं यो ददाति विमानं च विष्णवे भारते सति विष्णुलोके वसे सः अपि यावत् मन्वन्तरं परं चित्रयुक्ते च विपुले फलं तस्य चतुर्गुणं तस्य अर्धं शिबिकाधाने फलमेव लभेद्ध्रुवम् यो ददाति भक्तियुक्तः हरये दोलमन्दिरं विष्णुलोके वसेसोऽपि यावन्मन्वन्तरं शतं राजमार्गं सौदयुक्तं यः करोति पतिव्रते वर्षाणामयुतं सः अपि शक्रलोके महीयते ब्राह्मणेभ्यः अथ देवेभ्यः दाने समफलं लभेत् यद्धि दत्तं च तद्भुङ्क्ते न दत्तं न उपतिष्ठते भुक्त्वा स्वर्गादिजं सौख्यं पुण्यवान् जन्म भारते लभेत् विप्रकुलेषु एव क्रमेण एव उत्तमादिषु भारते पुण्यवान् विप्रः भुक्त्वा स्वर्गादिकं फलं पुनः सः अपि भवेत् विप्रश्च एवं च क्षत्रियादयः क्षत्रियो वा अथ वैश्यो वा कल्पकोटिशतेन च तपसा ब्राह्मणत्वं च न प्राप्नोति श्रुतम्
न अभुक्तं चीयते कर्म कल्पकोटिशतैरपि अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभं देवतीर्थसहायेन कायव्यूहेन शुध्यति एतत्ते कथितं किञ्चित् किं भूयः श्रोतुमिच्छसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां नवमस्कन्धे नारायणनारदसंवादे सावित्री उपाख्याने कर्मविपाकवर्णनं नाम 39 सर्वं जगदम्बार्पणमस्तु। अथ 30 सावित्री उवाच प्रयान्ति स्वर्गमन्यं च येन एव कर्मणा यम मानवाः पुण्यवन्तश्च तन्मे व्याख्यातुमर्हसि। धर्मराज उवाच अन्नदानं च विप्राय यः करोति च भारते अन्नप्रमाणवर्षं च शिवलोके महीयते। अन्नदानं महादानम् अन्येभ्यः अपि करोति यः अन्नदानप्रमाणं च शिवलोके महीयते। अन्नदानात् परं दानं न भूतं न भविष्यति न अत्र पात्रपरीक्षा स्यात् न नियमः कुचित्। देवेभ्यः ब्राह्मणेभ्यः वा ददाति च आसनं यदि महीयते विष्णुलोके वर्षाणाम् अयुतं सति। यो ददाति च विप्राय दिव्यां धेनुं पयस्विनीं तल्लोम मानवर्षं च विष्णुलोके महीयते। चतुर्गुणं पुण्यदिने तीर्थे शतगुणं फलं दानं नारायणक्षेत्रं फलं कोटिगुणं भवेत्। घां यो ददाति विप्राय भारते भक्तिपूर्वकं वर्षाणामयुतं चैव चन्द्रलोके महीयते। यश्च उभयमुखी दानं करोति ब्राह्मणाय च तल्लोममानवर्षं च विष्णुलोके महीयते। यो ददाति ब्राह्मणाय श्वेतच्छत्रं मनोहरं वर्षाणामयुतं सः अपि मोदते वरुणालये। विप्राय पीडित अङ्गाय वस्त्रयुग्मं ददाति च महीयते वायुलोके वर्षाणाम् अयुतं सति। यो ददाति ब्राह्मणाय शालग्रामं सवस्त्रकं महीयते स वैकुण्ठे यावच्चन्द्रदिवाकरौ। यो ददाति ब्राह्मणाय दिव्यां शय्यां मनोहरां महीयते चन्द्रलोके यावच्चन्द्रदिवाकरौ। यो ददाति प्रदीपं च देवेभ्यः ब्राह्मणाय च यावन्मन्वन्तरं सोऽपि वह्निलोके महीयते। करोति गजदानं च यदि विप्राय भारते यावदिन्द्रः नरः तावत् इन्द्रस्य अर्धासने वसेत्। भारते यो अश्वदानं च करोति ब्राह्मणाय च मोदते वारुणे लोके यावदिन्द्राः 14। प्रकृष्टां शिबिकां यो हि ददाति ब्राह्मणाय च मोदते वरुणः लोके यावदिन्द्रः 14। प्रकृष्टां वाटिकां यो हि ददाति ब्राह्मणाय च महीयते वायुलोके यावन्मन्वन्तरं सति। यो ददाति च विप्राय व्यजनं श्वेतचामरं महीयते वायुलोके वर्षाणाम् अयुतं ध्रुवं। धान्यं रत्नं यो ददाति चिरञ्जीवी भवेत् सुधी। दाता गृहीता तौ द्वौ च ध्रुवं वैकुण्ठगामिनौ। सततं श्रीहरेः नाम भारते यो जपेत् नरः स एव चिरञ्जीवी च ततः मृत्युः पलायते। यः नरः भारते वर्षे दोलनं कारयेत् सुधीः पूर्णिमा रजनीशेषे जीवन्मुक्तः भवेत् नरः। इह लोके सुखं भुक्त्वा याति अन्ते विष्णुमन्दिरं निश्चितं निवसेत् तत्र शतमन्वन्तर अवधि। फलम् उत्तरफल्गुन्यां ततोपि द्विगुणं भवेत्। कल्पान्तजीवी सः भवेत् इति आह कमलोद्भवः। तिलदानं ब्राह्मणाय यः करोति च भारते तिलप्रमाणवर्षं च मोदते शिवमन्दिरे तथा सुयोनिं सम्प्राप्य चिरञ्जीवी भवेत् सुखी। ताम्रपात्राय दानेन द्विगुणं च फलं भवेत्। स अलङ्कृतां च भोग्यां च स वस्त्रां सुन्दरीं प्रियां। यो ददाति ब्राह्मणाय भारते च पतिव्रतां महीयते चन्द्रलोके यावद् इन्द्रः 14। तत्र सर्व वेश्यया सार्धं मोदते च दिवानिशं। तथो गन्धर्वलोके च वर्षाणाम् अयुतं ध्रुवं। दिवानिशं कौतुकेन च ऊर्वश्या सह मोदते। तथो जन्मसहस्रं च प्राप्नोति सुन्दरी प्रियां सतीं सौभाग्ययुक्तां च कोमलां प्रियवादिनीं। प्रददाति फलं चारु ब्राह्मणाय च यो नरः फलप्रमाणवर्षं च शक्रलोके महीयते। पुनः सुयोनिं सम्प्राप्य लभते सुतम् उत्तमं। सफलानां च वृक्षाणां सहस्रं च प्रशंसितं। केवलं फलदानं वा
ब्राह्मणाय ददाति च सुचिरं स्वर्गवासं च कृत्वा याति च भारते नानाद्रव्यसमायुक्तं नानासस्यसमन्वितं ददाति यश्च विप्राय भारते विपुलं गृहं सुरलोके वसेत् सः अपि यावन्मन्वन्तरं शतं तथा सुयोनिं सम्प्राप्य स महाधनवान् भवेत् यो नरः सस्य संयुक्तां भूमिं च रुचिरां सति ददाति भक्त्या विप्राय पुण्यक्षेत्रे च भारते महीयते च वैकुण्ठे मन्वन्तरशतं ध्रुवं पुनः सुयोनिं सम्प्राप्य महांश्च भूमिपः भवेत् तं न त्यजति भूमिश्च जन्मनां शतकं परं श्रीमांश्च धनवांश्चैव पुत्रवांश्च ब्रजेश्वरः यो ब्रजं च प्रकृष्टं च ग्रामं दद्यात् द्विजाय च लक्षमन्वन्तरं चैव वैकुण्ठे स महीयते पुनः सुयोनिं सम्प्राप्य ग्रामलक्षसमन्वितं न जहाति च तं पृथ्वी जन्मनां लक्षमेव च सुप्रजं च प्रकृष्टं च पक्वसस्य समन्वितं नानापुष्करिणी वृक्ष फलवल्ली समन्वितं नगरं यश्च विप्राय ददाति भारते भुवि महीयते स कैलासे दशलक्ष इन्द्रकालकं पुनः सुयोनिं सम्प्राप्य राजेन्द्रः भारते भवेत् नगराणां च नियुतं च सः लभेत् न अत्र संशयः धरा तं न जहाति एव जन्मना अयुतं ध्रुवं परमैश्वर्यनियुतः भवेत् एव महीतले नगराणां च शतकं देशं योगी द्विजातये सुप्रकृष्टं मध्यकृष्टं प्रजायुक्तं ददाति च वापी तडागसंयुक्तं नानावृक्षसमन्वितं महीयते स वैकुण्ठे कोटिमन्वन्तर अवधि पुनः सुयोनिं सम्प्राप्य जम्बुद्वीपपतिः भवेत् परम ऐश्वर्यसंयुक्तः यथा शक्रः तथा भुवि महीतं न जहाति एव जन्मनां कोटिमेव च कल्पान्तजीवी स भवेत् राजराजेश्वरः महान् स्व अधिकारं समग्रं च यः ददाति द्विजातये चतुर्गुणं फलं च अन्ते भवेत् तस्य न संशयः जम्बूद्वीपं यः ददाति ब्राह्मणाय तपस्विने फलं शतगुणं च अन्ते भवेत् तस्य न संशयः जम्बूद्वीप महीदातुः सर्वतीर्थानि सेवितुः सर्वेषां तपसां कर्तुं सर्वेषां वासकारिणः सर्वदानप्रदातुश्च सर्वसिद्धेश्वरस्य च अस्ति एव पुनरावृत्तिः न भक्तस्य महेशितुः असंख्य ब्रह्मणां पाथं पश्यन्ति भुवन ईशितुः निवसन्ति मणिद्वीपे श्रीदेव्याः परमे पदे देवी मंत्र उपासकाश्च विहाय मानवीं तनुं विभूतिं दिव्यरूपं च जन्म मृत्युजराहरं लब्ध्वा देव्याश्च सारूप्यं देवी सेवां च कुर्वते पश्यन्ति ते मणिद्वीपे स खण्डं लोकसंशयम् नश्यन्ति देवाः सिद्धाश्च विश्वानि निखिलानि च देवी भक्ता न नश्यन्ति जन्म मृत्युजराहराः कार्तिके तुलसीदानं करोति हरये च यः युगत्रय प्रमाणं च मोदते हरिमन्दिरे पुनः सुयोनि सम्प्राप्य हरिभक्तिं लभे ध्रुवं जितेन्द्रियाणां प्रवरः स भवेत् भारते भुवि मध्ये यः स्नाति गङ्गायाम् अरुणोदयकालतः युग षष्टिसहस्राणि मोदते हरिमन्दिरे पुनः सुयोनिं सम्प्राप्य विष्णुमन्दिरं लभे ध्रुवं त्यक्त्वा च मानुषं देहं पुनर्याति हरेः पदं न अस्ति तत् पुनरावृत्तिः वैकुण्ठात् च महीतले करोति हरिदास्यं च तथा सारूप्यमेव च नित्यस्नायी च गङ्गायां स पूतः सूर्यवद्भुवि पदे पदे अश्वमेधस्य लभते निश्चितं फलं तस्य एव पादरजसा सद्यः पूता वसुन्धरा मोदते स च वैकुण्ठे यावच्चन्द्रदिवाकरौ पुनः सुयोनिं सम्प्राप्य हरिभक्तिं लभे ध्रुवं जीवन्मुक्तः अतितेजस्वी तपस्वी प्रवरः भवेत् स्वधर्मनिरतः शुद्धः विद्वांश्च सः जितेन्द्रियः मीनकर्कटयोः मध्ये गाढं तपति भास्करः भारते यः ददाति एव जलमेव सुवासितं स मोदते च कैलासे यावद् इन्द्राः चतुर्दश पुनः सुयोनिं सम्प्राप्य रूपवांश्च सुखी भवेत् शिवभक्तश्च तेजस्वी वेदाङ्गपारगः वैशाखे सक्थुदानं च यः करोति द्विजातये सक्तेः प्रमाण अब्धं मोदते शिवमन्दिरे
करोति भारते योगी कृष्णजन्माष्टमी व्रतं शतजन्मकृतं पापं मुच्यते न अत्र संशयः वैकुण्ठे मोदते सोऽपि यावद् इन्द्राः चतुर्दश पुनः सुयोनिं सम्प्राप्य कृष्णे भक्तिं लभे ध्रुवम् इह एव भारते वर्षे शिवरात्रिं करोति यः मोदते शिवलोके सः सप्तमन्वन्तर अवधि शिवाय शिवरात्रौ च बिल्वपत्रं ददाति यः पत्रवानयुगं तत्र मोदते शिवमन्दिरे पुनः सुयोनिं सम्प्राप्य शिवभक्तिं लभे ध्रुवं विद्यावान् पुत्रवान् श्रीमान् प्रजावान् भूमिमान् भवेत् चैत्रमासे अथवा माघे शङ्करं यो अर्चयेत् प्रति करोति नर्तनं भक्त्या वेत्रपाणिः दिवानिशं मासं वापि अर्धमासं वा 10-7 दिनानि च दिनमानयुगं सोऽपि शिवलोके महीयते श्रीरामनवमीं योगी करोति भारते पुमान् सप्तमन्वन्तरं यावत् मोदते विष्णुमन्दिरे पुनः सुयोनिं सम्प्राप्य रामभक्तिं लभे ध्रुवं जितेन्द्रियाणां प्रवरः महांश धनवान् भवेत् शारदीयां महापूजां प्रकृतेः यः करोति च महिषैः चागलैः मेषैः खड्गैः अर्भकादिभिः सति नैवेद्यैः उपहारैश्च धूपदीपादिभिः तथा नृत्यगीतादिभिः वाद्यैः नानाकौतुकमङ्गलं शिवलोके वसेत्सोऽपि सप्तमन्वन्तर अवधि पुनः सुयोनिं सम्प्राप्य नरः बुद्धिं च निर्मलाम् अतुलां श्रियमाप्नोति पुत्रपौत्रविवर्धनीं महाप्रभावयुक्तश्च गजबाजीसमन्वितः राजराजेश्वरः सः अपि भवेत् एव न संशयः ततः शुक्लाष्टमीं प्राप्य महालक्ष्मीं च यो अर्चयेत् नित्यं भक्त्या पक्षम् एकं पुण्यक्षेत्रे च भारते दत्वा तस्यै प्रकृष्टानि च उपचाराणि 16 गोलोके च वसेत्सोऽपि यावद् इन्द्राः 14 पुनः सुयोनिं सम्प्राप्य राजराजेश्वरः भवेत् कार्तिकी पूर्णिमायां च कृत्वा तु रासमण्डलं गोपानां शतकं कृत्वा गोपीनां शतकं तथा शिलायां प्रतिमायां च श्रीकृष्णं राधया सह भारते पूजयेत् भक्त्या च उपचाराणि 16 गोलोके वसते सोऽपि यावद्वै ब्रह्मणो वयः भारतं पुनरागत्य कृष्णे भक्तिं लभे दृढां क्रमेण सुदृढां भक्तिं लब्ध्वा मन्त्रं हरेः अहो देहं त्यक्त्वा च गोलोकं पुनरेव प्रयाति सः ततः कृष्णस्य सारूप्यं पार्षदप्रवरः भवेत् पुनः तत्पतनं नास्ति जरा मृत्युहरः भवेत् शुक्लां वापि अथवा कृष्णां करोति एकादशीं च यः वैकुण्ठे मोदते सोऽपि यावद्वै ब्रह्मणो वयः भारते पुनरागत्य कृष्णभक्तिं लभे ध्रुवं क्रमेण भक्तिं सुदृढां करोति एकां हरेः अहो देहं त्यक्त्वा च गोलोकं पुनरेव प्रयाति सः ततः कृष्णस्य सारूप्यं सम्प्राप्य पार्षदः भवेत् पुनः तत्पतनं नास्ति जरामृत्युहरः भवेत् भाद्रे च शुक्लद्वादश्यां यः शक्रं पूजयेत् नरः 6 वर्षसहस्राणि शक्रलोके महीयते रविवारे च संक्रान्त्यां सप्तम्यां शुक्लपक्षके सम्पूज्य अर्कं कविष्य अन्नं यः करोति च भारते महीयते सः अर्कलोके यावद् इन्द्राः 14 भारतं पुनरागत्य च आरोगी श्रीयुतः भवेत् ज्येष्ठकृष्णचतुर्दश्यां सावित्रीं योगी पूजयेत् महीयते ब्रह्मलोके सप्तमन्वन्तर अवधि पुनर्महीं समागत्य श्रीमान् अतुलविक्रमः चिरञ्जीवी भवेत् सोऽपि ज्ञानवान् सम्पदायुतः माघस्य शुक्लपञ्चम्यां पूजयेत् यः सरस्वती संयतः भक्तितः दत्त्वा च उपचाराणि 16 महीयते मणिद्वीपे यावद् ब्रह्मदिवानिशं सम्प्राप्य च पुनर्जन्म स भवेत् कविपण्डितः गां सुवर्णादिकं यः हि ब्राह्मणाय ददाति च नित्यं जीवनपर्यन्तं भक्तियुक्तश्च भारते गवां रोमप्रमाण अब्धं द्विगुणं विष्णुमन्दिरे मोदते हरिणा सार्धं क्रीडा कौतुकमङ्गलैः तदन्ते पुनरागत्य राजराजेश्वरः भवेत् श्रीमान् पुत्रवान् विद्वान् ज्ञानवान् सर्वतः सुखी भोजयेत् यः अपि मिष्ट अन्नं ब्राह्मणेभ्यश्च भारते विप्रलोम प्रमाण अब्धं मोदते विष्णुमन्दिरे ततः पुनरिह आगत्य सुखी च धनवान् भवेत् विद्वान् सुचिरञ्जीवी च श्रीमान् अतुलविक्रमः यो भक्ति वा ददाति एव हरेः नामानि भारते युगं नाम प्रमाणं च विष्णुलोके महीयते ततः पुनरिह आगत्य च सुखी धनवान् भवेत् यदि नारायणक्षेत्रे फलं कोटिगुणं भवेत् नाम्नां कोटिं हरेः यो हि क्षेत्रे नारायणे जपेत्
सर्वपाप विनिर्मुक्तः जीवन्मुक्तः भवेत् ध्रुवं न लभेत् स पुनर्जन्म वैकुण्ठे स महीयते लभेत् विष्णोः च सारूप्यं न तस्य पतनं भवेत् विष्णुभक्तिं लभेत् सोऽपि विष्णु सारूप्यमाप्नुयात् शिवं यः पूजयेत् नित्यं कृत्वा लिङ्गं च पार्थिवं यावत् जीवनपर्यन्तं स याति शिवमन्दिरं मृदः रेणुप्रमाण अब्धं शिवलोके महीयते ततः पुनरिह आगत्य राजेन्द्रः भारते भवेत् शिलां च पूजयेत् नित्यं शिलातोयं च भक्ष्यति महीयते च वैकुण्ठे यावद्वै ब्रह्मणः शतं ततो लब्ध्वा पुनर्जन्म हरिभक्तिं च दुर्लभां महीयते विष्णुलोके न तस्य पतनं भवेत् तपांसि चैव सर्वाणि व्रतानि निखिलानि च कृत्वा तिष्ठति वैकुण्ठे यावद् इन्द्रः 14 ततो लब्ध्वा पुनर्जन्म राजेन्द्रः भारते भवेत् ततो मुक्तः भवेत् पश्चात् पुनर्जन्म न विद्यते यः स्नात्वा सर्वतीर्थेषु भुवः कृत्वा प्रदक्षिणां स तु निर्वाणतां याति न च जन्म भवेद्भुवि पुण्यक्षेत्रे भारते च यो अश्वमेधं करोति च अश्वलोमं मिथ अब्धं च शक्रस्य अर्धासनं भजेत् चतुर्णां राजसूये फलम् आप्नोति मानवः सर्वेभ्यः अपि मखेभ्यः हि परः देवीमकः स्मृतः विष्णुना च कृतः पूर्वं ब्रह्मणा च वरानने शङ्करेण महा ईशेन त्रिपुर असुरनाशने शक्तियज्ञः प्रधानश्च सर्वयज्ञेषु सुन्दरी न अनेन सदृशः यज्ञः त्रिषु लोकेषु विद्यते दक्षिणे च कृतः पूर्वं महान् संवादसंयुतः बभूव कलहः यत्र दक्ष शङ्करयोः सति शेपुश्च नन्दिनं विप्राः नन्दी विप्रांश कोपतः यद्धेतोः दक्षयज्ञं च बभञ्ज चन्द्रशेखरः चकारदेवी यज्ञं सह पुरा दक्षः प्रजापतिः धर्मश्च कश्यपश्चैव शेषश्चापि च कर्दमः स्वयंभुवः मनुश्चैव तत्पुत्रश्च प्रियव्रतः शिवः सनत्कुमारश्च कपिलश्च ध्रुवः तथा राजसूयसहस्राणां फलम् आप्नोति निश्चितं देवी यज्ञात् परो यज्ञः नास्ति वेदे फलप्रदः वर्षाणां शतजीवी च जीवन्मुक्तः भवेत् ध्रुवं ज्ञानेन तेजसा चैव विष्णुतुल्यः भवेतिह देवानां च यथा विष्णुः वैष्णवानां च नारद शास्त्राणां च यथा वेदाः वर्णानां ब्राह्मणः यथा तीर्थानां च यथा गंगा पवित्राणां शिवः यथा एकादशी व्रतानां च पुष्पाणां तुलसी यथा नक्षत्राणां यथा चन्द्रः पक्षिणां गरुडः यथा यथा स्त्रीणां च प्रकृति राधा वाणी वसुन्धरा शीघ्राणां च इन्द्रियाणां च चञ्चलानां मनो यथा प्रजापतीनां ब्रह्मा च प्रजानां च प्रजापतिः वृन्दावनं वनानां च वर्षाणां भारतं यथा श्रीमतां च यथा श्रीश्च विदुषां च सरस्वती पतिव्रतानां दुर्गा च सौभाग्यानां च राधिका देवी यज्ञः तथा वत्से सर्वयज्ञेषु वामिनी अश्वमेधशतेन एव शक्रत्वं च लभेत् ध्रुवं सहस्रेण विष्णुपदं सम्प्राप्तः पृथुः एव च स्नानं च सर्वतीर्थानां सर्वयज्ञेषु दीक्षणं सर्वेषां च व्रतानां च तपसां फलमेव च पाठे चतुर्णां वेदानां प्रादक्षिण्यं भुवः तथा फलभूतम् इदं सर्वं मुक्तिदं शक्तिसेवनं पुराणेषु च वेदेषु च इतिहासेषु सर्वतः निरूपितं सारभूतं देवी पादाम्बुज अर्चनं तद्वर्णनं न च तद्ध्यानं तन्नाम गुणकीर्तनं तत्स्तोत्रस्मरणं चैव वन्दनं जपमेव च तत्पादोदक नैवेद्यं भक्षणं नित्यमेव च सर्वसम्मतम् इत्येवं सर्व ईप्सितम् इदं सति भज नित्यं परब्रह्म निर्गुणं प्रकृतिं परां गृहाण स्वामिनं वत्से सुखं वस च मन्दिरे अयं ते कथितः कर्म विपाकः मङ्गलः नृणां सर्व ईप्सितः सर्वमतः तत्त्वज्ञानप्रदः परः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे यमेन कर्मविपाककथनं नाम 30 सर्वं जगदम्बार्पणमस्तु।